हरिः ओम् नमस्सर्वेभ्यः। अष्टाध्यायी परिचयः इत्यस्य अद्य 24तमः पाठः। अस्मिन् वर्गे प्रातिपदिकानां सन्दर्भेण किञ्चित् अध्ययनं कुर्मः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्माकं वर्गस्य द्वे प्रयोजने अष्टाध्याय्याः आहत्य षट्शतस्य सूत्राणां व्याख्यासहितम् उदाहरणसहितं च अध्ययनं, तथा च अष्टाध्याय्याः प्रथमाध्यायस्य प्रथमपादस्य द्वितीयपादस्य च कण्ठस्थीकरणम्। ह्यस्तने पाठे सुबन्तप्रकरणस्य अध्ययनम् अस्माभिः प्रारब्धम्। तत्र वर्गस्य आदौ एव मया व्याकरणस्य मूलं समीकरणं प्रकृतिः प्लस् प्रत्ययः इस् इक्वल् टु पदम् इत्यस्मिन् विषये किञ्चित् उक्त्वा, तदनन्तरं सुबन्तप्रक्रियायाः सन्दर्भेण अस्य समीकरणस्य स्वरूपं किं भवति इति चेत् प्रातिपदिकं प्लस् सुप् प्रत्ययः इस् इक्वल् टु सुबन्तम् इत्यस्मिन् विषये चर्चा कृता। तदनन्तरं ह्यस्तने पाठे प्रातिपदिकं प्लस् सुप्रत्ययः इत्यस्य अंशस्य सुप्रत्ययः इति विषयं स्वीकृत्य तत्र सुप्रत्ययानां विशेषरूपेण चिन्तनं कृतम्। अद्य तस्मात् विरुद्धं कुर्मः। प्रातिपदिकम् इत्यस्य अंशस्य ग्रहणं कृत्वा तस्मिन् विषये अद्य विस्तरेण चिन्तनं कुर्मः। तदनन्तरं च अग्रिमात् पाठात् आरभ्य तत्र प्लस् इति यदस्ति इत्युक्ते प्रातिपदिकं तथा च सुप्रत्ययः एतयोः मेलनं कथं भवति इत्यस्य सूत्राणां क्रमेण अग्रिमात् वर्गात् आरभ्य अध्ययनम् अस्माभिः करिष्यते। अतः अद्यतनपाठः अस्ति प्रातिपदिकम् इति। The class is pretty long. I will probably not stop for questions. If there are any questions, raise your hands. Otherwise, I'll not ask in between. Let's start with the basics. यद् अस्माभिः पूर्वमेव अधीतं। किं नाम प्रातिपदिकम् इति चेत् तत्र सूत्रद्वयम् अर्थवदधातुरप्रत्ययः प्रातिपदिकं। तत्र प्रत्ययम् अप्रत्ययम् इत्युक्ते प्रत्ययान्तं वर्जयित्वा अवशिष्टस्य प्रातिपदिकसंज्ञा भवति। इत्युक्ते धातुः नास्ति, प्रत्ययः नास्ति, प्रत्ययान्तः नास्ति, सः शब्दः प्रातिपदिकसंज्ञकः। अतः कृदन्तस्य तद्धितान्तस्य स्त्रीप्रत्ययान्तशब्दस्य अत्र प्रातिपदिकसंज्ञा अनेन सूत्रेण न भवति। निषिध्यते इति तत्र स्लैड् मध्ये उक्तमस्ति। अत्र विशेषः निषेधः नास्ति, परन्तु अप्रत्ययः इति निगेशन् तत्र उक्तं, निषेधः कृतः, अतः तादृशं मया अत्र उक्तं। परन्तु विशेषरूपेण निषेधः नास्ति, केवलं प्रातिपदिकसंज्ञा तान् विहाय अन्येषां भवति इति आशयः। अस्य सूत्रस्य कानिचन उदाहरणानि। साक्षात् रूपेण ये शब्दाः अव्युत्पन्नाः इत्युक्ते हा हा कस्यचन गन्धर्वस्य नाम, हु हु डित्थ कपित्थ, एते साक्षात् रूपेण अव्युत्पन्नशब्दाः। एते अर्थवन्तः परन्तु धातुसंज्ञकाः न, प्रत्ययान्ताः अपि न, ते अत्र प्रातिपदिकसंज्ञकाः भवन्ति। किञ्च उणादिप्रत्ययान्तशब्दाः ते अपि पाणिनीयव्याकरणे अव्युत्पन्नरूपेण एव स्वीक्रियन्ते। भाष्यकारेण उणादीनि अव्युत्पन्नानि प्रातिपदिकानि इति उक्तमस्ति। अतः उणादिप्रत्ययान्ताः ये शब्दाः ते अपि अप्रत्ययान्ताः इत्येव स्वीकृत्य अर्थवत्वात् अनेन सूत्रेण प्रातिपदिकसंज्ञां प्राप्नुवन्ति। इदं प्रथमं सूत्रं। द्वितीयं सूत्रं तु कृत्तद्धितसमासाश्च कृत्प्रत्ययान्तशब्दाः तद्धितप्रत्ययान्तशब्दाः तथा च समासप्रक्रियया सिद्धाः शब्दाः प्रातिपदिकसंज्ञकाः सन्ति। कृत्प्रत्ययान्तानां तद्धितप्रत्ययानां समासस्य अपि अत्र उदाहरणानि दत्तानि सन्ति। स्त्रीप्रत्ययानां सन्दर्भेण अस्माभिः दृष्टं साक्षात् तेषां प्रातिपदिकसंज्ञा न वर्तते, परन्तु लिङ्गविशिष्टपरिभाषया प्रातिपदिकसदृशमेव तेषां ग्रहणं भवति। अतः अस्मिन् प्रकरणे अस्माकं वर्गे मया नित्यं स्त्रीप्रत्ययान्तप्रातिपदिकानि नो चेत् स्त्रीलिङ्गप्रातिपदिकानि इत्येव निर्देशः निरन्तरं क्रियते। तत्र प्रातिपदिकसदृशः तेषां व्यवहारः इति आशयः। इति सर्वं प्रातिपदिकम् इति संज्ञायाः विषये। इदानीं प्रातिपदिकानां लिङ्गस्य विषये किञ्चित् पश्यामः। अयं विषयः अपि सर्वैः ज्ञातपूर्वः एव। लिङ्गम् इति शब्दस्य संस्कृते अर्थः चिह्नम् इति अस्ति, एन् इण्डिकेटर्। पदार्थस्य सन्दर्भेण इदं लिङ्गं त्रिविधं: पुल्लिङ्गं, स्त्रीलिङ्गं तथा च नपुंसकलिङ्गम्। अग्रिमे प्रकरणे इन् द 6th मॉड्यूल ऑफ आवर कोर्स
I'm going to spend a full class on explaining what is Pullingam, what is Strilingam, and what is Napumsakalingam. Phenomenal Shastra Vishay is there. You will be blown off how detailed our Shastrakaras have thought about these three terms. परंतु सः विषयः अग्रिमप्रकरणस्य सन्दर्भेण अस्ति. इदानीं तु पुल्लिङ्गं स्त्रीलिङ्गं नपुंसकलिङ्गम् इत्युक्ते अस्माकं मनसि यः अर्थः प्राक् एव प्रारम्भात् एव वर्तते तम् अर्थम् एव स्वीकृत्य अग्रे गच्छामः. इत्युक्ते सः इति सर्वनाम्नः सह पुल्लिङ्गशब्दाः प्रयुज्यन्ते, सा इत्यनेन सह स्त्रीलिङ्गशब्दाः प्रयुज्यन्ते इत्यादिकम्. एतद् लिङ्गं पदार्थानां सन्दर्भेण अस्ति. तस्य पदार्थस्य भाषायां यदा निर्देशः भवति तदा तस्य पदार्थस्य निर्देशार्थं कृते प्रयुक्तं यत् प्रातिपदिकं तदपि त्रिलिङ्गवाचकम्. इत्युक्ते अत्र मया भेदः कृतः अस्ति. पदार्थस्य लिङ्गं तत् मूलरूपेण अस्माभिः अवगन्तव्यं. तस्य पदार्थस्य वाचकः भाषायां प्रयुज्यमानः यः शब्दः तस्य लिङ्गं तस्मात् लिङ्गात् एव अग्रे अस्माभिः स्वीकर्तुं शक्यते. अतः पुल्लिंग प्रातिपदिकानि इत्युक्ते ये पदार्थाः पुल्लिंगवाचकाः सन्ति तेषां निर्देशकानि प्रातिपदिकानि. राम, मुनि, पितृ, विद्वस् एतानि पुल्लिंग प्रातिपदिकानि. स्त्रीलिंग प्रातिपदिकानि नदी, माला, मातृ, सरित्. अत्र स्त्रीलिंग प्रातिपदिकानि यथा मया उक्तं प्रातिपदिकम् इत्येव शब्देन मया अत्र व्यवहारः क्रियते, सुलभः अस्ति. नपुंसकलिंग प्रातिपदिकानि फल, वारी, मधु, जगत् इत्येतानि नपुंसकलिंग प्रातिपदिकानि. तत्र पुल्लिंग स्त्रीलिंग प्रातिपदिकानां सन्दर्भे एकम् अवगन्तव्यं. पुल्लिंग प्रातिपदिकानि दीर्घान्तानि अपि भवितुम् अर्हन्ति. यथा हा हा इति आकारान्त पुल्लिंग प्रातिपदिकमस्ति. सेनानी इति ईकारान्त पुल्लिंग प्रातिपदिकमस्ति. अनेन प्रकारेण पुल्लिंग प्रातिपदिकानि दीर्घान्तानि अपि भवितुम् अर्हन्ति. स्त्रीलिंग प्रातिपदिकानि अपि दीर्घान्तानि भवितुम् अर्हन्ति. नदी, माला एतानि दीर्घान्तानि प्रातिपदिकानि. एवमेव ह्रस्वान्तानि अपि पुल्लिंग प्रातिपदिकानि सन्ति. राम इति ह्रस्वान्तमस्ति, पितृ इति ह्रस्वान्तमस्ति. स्त्रीलिंगे अपि ह्रस्वान्तानि प्रातिपदिकानि सन्ति. मति इति ह्रस्वान्तमस्ति, धेनु इति ह्रस्वान्तमस्ति. अतः पुल्लिंगेषु स्त्रीलिंगेषु च ह्रस्वान्तानि दीर्घान्तानि च प्रातिपदिकानि सन्ति. परन्तु नपुंसकलिंगे केवलं ह्रस्वान्तानि एव प्रातिपदिकानि सन्ति. यत् दीर्घस्वरान्तं प्रातिपदिकं मूलरूपेण विद्यते तस्य ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण आदौ ह्रस्वादेशः भवति, तदनन्तरं तस्मात् सुप्रत्ययः विधीयते. अतः ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रम् अस्माभिः अग्रे द्रष्टव्यं. प्रातिपदिकस्य नपुंसके ह्रस्वादेशः भवति. इत्युक्ते कथञ्चित् कस्याचित् कयाचित् प्रक्रियया किञ्चित् नपुंसकलिङ्गवाचकं प्रातिपदिकं दीर्घान्तं सिद्ध्यति चेदपि ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन तस्य आदौ ह्रस्वादेशः भवति. कदा भवति? प्रातिपदिक अवस्थायामेव भवति. प्रातिपदिकस्य ह्रस्वः भवति इति अत्र उक्तम् अस्ति. अङ्गस्य ह्रस्वः न, प्रातिपदिकस्य एव ह्रस्वः भवति. उदाहरणं किं? श्रीं पाति तत्कुलं. पाति इत्युक्ते रक्षति. तत्कुलं, कुलम् इत्युक्ते फैमिली, जनरेशन. तत्कुलं यत् लक्ष्म्याः रक्षणं करोति. श्रीं पाति तत्कुलम्. अत्र श्री इति उपपदं, पा इति धातुः, अत्र विच् इति कश्चन कृत् प्रत्ययः विधीयते. श्री प्लस पा प्लस विच् इत्यत्र श्रीपा इति आकारान्त शब्दः सिद्ध्यति. अयं त्रिलिङ्गवाचकः शब्दः. इत्युक्ते श्रीं पाति सः पुरुषः इत्यत्रापि श्रीपा इति प्रातिपदिकं पुल्लिङ्गे प्रयुज्यते. श्रीं पाति सा स्त्री इत्यत्रापि श्रीपा इति प्रातिपदिकं स्त्रीलिङ्गे प्रयुज्यते. किञ्च श्रीं पाति तत्कुलं तद्मित्रं तद्नगरम् इत्यत्र श्रीपा इति प्रातिपदिकं नपुंसकलिङ्गे अपि प्रयुज्यते. अनेन प्रकारेण त्रिलिङ्गवाचकम् इदं प्रातिपदिकं. परन्तु अत्र नपुंसकलिङ्गे किं भवति? श्रीपा इति दीर्घान्तः यः शब्दः तस्य ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वादेशे कृते आकारस्य ह्रस्वादेशः अकारः श्रीप इति प्रातिपदिकस्य नूतनं रूपं जायते. तत्र अग्रे फलसदृशं रूपाणि भवन्ति. अनेन प्रकारेण नपुंसकलिङ्गप्रातिपदिकानि सर्वदा ह्रस्वान्तानि एव सन्ति इति नियमः. एतेषां सर्वेषां शब्दानां लिङ्गस्य ज्ञानं कथं भवति? पुल्लिङ्गम् अस्ति, स्त्रीलिङ्गम् अस्ति, नपुंसकलिङ्गम् अस्ति वा इति चेत् तत्र भाष्ये एका पङ्क्तिः विद्यते.
लोकाश्रयत्वात् लिंगस्य ज्ञानं भवति। लोकाश्रयत्वात् इत्युक्ते लोके शिष्टेषु शास्त्रे पंडितेषु पदार्थानां लिंगस्य यथा प्रयोगः क्रियते तत् श्रुत्वा तत् दृष्ट्वा अस्माभिः अपि तादृशः एव प्रयोगः करणीयः। अतः पदार्थानां तद्वाचक प्रातिपदिकानां च लिंगं लोकप्रयोगान् शिष्टप्रयोगान् दृष्ट्वा एव अस्माभिः निर्णेतव्यम् इति आशयः। एतस्य शिष्टप्रयोगस्य एव सम्पूर्णरूपेण निर्देशार्थं लिङ्गानुशासनम् इति अपि ग्रन्थः निर्मितः वर्तते। अस्माभिः पूर्वं ग्रन्थपरिचयस्य वर्गे अस्य ग्रन्थस्य विषये अधीतमस्ति। पाणिन्यलिङ्गानुशासनम् इति ग्रन्थः। अस्मिन् ग्रन्थे बहूनां प्रातिपदिकानां लिङ्गनिर्धारणस्य सूत्राणि वर्तन्ते। तत्र भिन्नाः अधिकाराः सन्ति। स्त्र्यधिकारः, स्त्र्यधिकारे कानिचन सूत्राणि सन्ति। मातृ, दुहितृ, स्वश्रु, यातृ एते ऋकारान्ताः शब्दाः स्त्रीलिङ्गवाचकाः इति अत्र आशयः। लोके यद् दृष्टं शिष्टैः यथा प्रयुक्तं तस्य एव अत्र सम्यक् रूपेण परिगणनं कृतमस्ति। कान्फ्लिक्ट् नास्ति। तत्र यथा पंडितैः उच्यते पंडितैः प्रयुज्यते तथैव अत्रापि निर्देशः वर्तते। अनेन प्रकारेण अत्र भिन्नाः अधिकाराः सन्ति। आदौ स्त्र्यधिकारः अस्ति, तदनन्तरं पुल्लिङ्गाधिकारः अस्ति। पुल्लिङ्गे विद्यमानाः शब्दाः तत्र प्रातिपदिकानि उक्तानि सन्ति। पुल्लिङ्गाधिकारात् अनन्तरं नपुंसकाधिकारः अस्ति। नपुंसकलिङ्गात् अनन्तरं स्त्री पुंसाधिकारः अस्ति। केचन शब्दाः स्त्रीलिङ्गे अपि प्रयुज्यन्ते पुल्लिङ्गे अपि प्रयुज्यन्ते। यथा इयं वा गौः, गौः कौ इति शब्दः पुल्लिङ्गे अपि अस्ति स्त्रीलिङ्गे अपि अस्ति, समाने एव अर्थे। मृत्युः, अयं शब्दः पुल्लिङ्गे अपि अस्ति, सः मृत्युः, स्त्रीलिङ्गे अपि अस्ति, सा मृत्युः। अनेन प्रकारेण स्त्री पुंसाधिकारः द्वयोः लिङ्गयोः ये शब्दाः प्रयुज्यन्ते तेषाम् अत्र परिगणनं कृतमस्ति। एवमेव पुं नपुंसकाधिकारः, पुल्लिङ्गे नपुंसकलिङ्गे च ये शब्दाः प्रयुज्यन्ते। घृत, घी इति आज्यम् इति शब्दः अत्र नपुंसकलिङ्गे अपि साधु अस्ति। इदं घृतम्, अयं घृतः पुल्लिङ्गे अपि अस्ति। अनेन प्रकारेण अत्र भिन्नेषु अधिकारेषु उदाहरणानि सूत्ररूपेण निबद्धानि सन्ति। तदनन्तरम् अन्ते अविशिष्टलिङ्गम् इति अपि कश्चन अधिकारः वर्तते। तत्र यथा मया ह्यस्तने वर्गे उक्तं केचन शब्दाः विशिष्टलिङ्गवाचकाः न सन्ति। पञ्चन्, षट्, सप्तन् इत्यादयः तेषाम् अत्र परिगणनं कृतमस्ति। अस्मिन् विषये किञ्चित् अनन्तरं विस्तरेण वदामि। परन्तु अत्र लिङ्गानुशासनम् इत्यस्मिन् ग्रन्थे एते भिन्नाः सर्वे अधिकाराः अत्र लिङ्क् अपि लिङ्गानुशासनम् इत्यस्य दत्ता वर्तते। प्रारम्भे एकं सूत्रं पश्यामः। ह्रस्वो नपुंसके प्रातिपदिकस्य क्लीबे इत्युक्ते नपुंसके, क्लीबम् इत्युक्ते नपुंसकं, क्लैब्यमास्मगमः पार्थ, क्लैब्यम् इत्युक्ते नपुंसकस्य भावः। सो क्लीबे प्रातिपदिकस्य अजन्तस्य ह्रस्वः स्यात्। ह्रस्वः नपुंसके प्रातिपदिकस्य नपुंसके ह्रस्वादेशः भवति। तत्र येषां वर्णानां ह्रस्वदीर्घभेदौ स्तः तत्र तु निर्णयः सरलः। आकारस्य अकारः, ईकारस्य इकारः, ऊकारस्य उकारः इति सरलः। परन्तु केचन स्वराः केवलं दीर्घवाचकाः सन्ति। ए, ऐ, ओ, औ तेषां ह्रस्वादेशः क्रियते इत्युक्ते कः अर्थः इति चेत् ए च वर्णानां ह्रस्वादेशे उच्चारणस्थानस्य आधारेण इक् वर्णः आदेशरूपेण विधीयते। इत्युक्ते एकारस्य तथा च ऐकारस्य ह्रस्वादेशे इकारः भवति, ओकारस्य औकारस्य च ह्रस्वादेशे उकारः भवति। अनेन प्रकारेण आकारस्य अकारः, ईकारस्य इकारः, ऊकारस्य उकारः, ए ऐ एतयोः इकारः, ओ औ एतयोः उकारः। अनेन प्रकारेण तत्र ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण ह्रस्वादेशः क्रियते। सो श्रीं पाति तत्कुलं, श्रीपा इति सिद्धे श्रीपं कुलं, श्रीप इति प्रातिपदिकं सिद्ध्यति। ग्रामं नयति तत्कुलं, ग्रामं नयति लीड्स टुवर्ड्स अ विलेज। सो ग्राम इति उपपदं, नी इति धातुः, क्विप् इति किञ्चन प्रातिपदिकं, ग्रामणि इति शब्दः सिद्ध्यति। तत्र ईकारस्य ह्रस्वादेशे कृते ग्रामणि इति वारिशब्दसदृशानि रूपाणि भवन्ति। तत् ग्रामणि कुलम्। रायम् अतिक्रान्तं तत् चित्रम्। अत्र मूलरूपेण रै इति प्रातिपदिकमस्ति। रै इत्युक्ते धनं। रायम् अतिक्रान्तं, द पेंटिंग इज बियॉन्ड ऑल कॉस्ट्स, सो इट इज इनवैल्यूएबल इति अर्थः।
रायम् अतिक्रान्तं तत् चित्रम् अति प्लस रै इति समासः क्रियते, तत्पुरुषसमासः अस्ति। अतिरै चित्रं, तत्र अतिरै इति प्रातिपदिकस्य ह्रस्वादेशे कृते ऐकारस्य ह्रस्वादेशः इकारः अतिरि चित्रम्। नावम् अतिक्रान्तं तत् पत्रम्, a letter which has crossed the nauka, whatever it means, it's just a hypothetical prayoga. Navam atikrantam tat patram, ati plus nau, ati nau iti aukarantam pratipadikam नपुंसकलिंगे अतिनु इति ह्रस्वादेशः भवति। केवलं नपुंसके एव यदि नावम् अतिक्रान्तः सः पुरुषः इति वदामश्चेत् अतिनौ इत्येव तिष्ठेत्। एवमेव नावम् अतिक्रान्ता सा स्त्री इत्यत्रापि परिवर्तनं न भवति, केवलं नपुंसकलिंगे एव अत्र ह्रस्वादेशः भवति। अतः दलकृत्यं नपुंसके इति किमर्थं? नावम् अतिक्रान्तः राजा इत्यत्र अतिनौः राजा इत्येव प्रथमान्तं रूपम्, अत्र अतिनु इति परिवर्तनं न भवति। किंच प्रातिपदिकस्य इति किमर्थं? पदस्य सुबन्तस्य नो चेत् तिङन्तस्य ह्रस्वादेशः न भवति, प्रातिपदिकस्य एव ह्रस्वादेशः भवति। अतः फले इति नपुंसके अस्ति, एकारान्तम् अपि अस्ति, परन्तु इदं प्रातिपदिकं न, इदं प्रथमायाः द्विवचनस्य रूपम्, अस्य अत्र ह्रस्वादेशः न भवति। अतः ह्रस्वादेशः कस्य भवति? नपुंसकस्य एव, पुल्लिङ्गस्त्रीलिङ्गयोः न, तथा च प्रातिपदिकस्य एव, पदस्य न इति अत्र दलकृत्येन अस्माभिः प्रतिपादितम्। अग्रे गच्छामः। अग्रे स्त्रीलिंग प्रातिपदिकानां विषये किञ्चित् वदामि। पुल्लिंग नपुंसकलिङ्गयोः तु इदानीम् अग्रे अध्ययनं नावश्यकं, सरलः विषयः। स्त्रीलिंग प्रातिपदिकानि द्विप्रकारकाणि सन्ति, प्रायेण इदमपि भवद्भिः पूर्वम् अधीतं स्यात्। स्त्रीलिंग प्रातिपदिकानि द्विप्रकारकाणि। प्रथमं तु स्त्री प्रत्ययान्तानि प्रातिपदिकानि। ह्यस्तनवर्गे मया टाप् डाप् चाप् नीप् नीष् ङीन् एते प्रत्ययाः उक्ताः। एते सर्वे प्रत्ययाः, एतेषु कश्चन प्रत्ययः यस्य अन्ते अस्ति तादृशं प्रातिपदिकम्, इत्युक्ते लिङ्गविशिष्टपरिभाषया तत्र प्रातिपदिकसदृशः व्यवहारः, तादृशानि प्रातिपदिकानि। माला इति आबन्तम् अस्ति, देवी इति ञन्तम् अस्ति, चञ्चू इति ऊङन्तम् अस्ति। अनेन प्रकारेण एतानि स्त्रीप्रत्ययान्तप्रातिपदिकानि स्त्रीलिङ्गे प्रयुज्यन्ते। परन्तु यथा मया पूर्वस्मिन् वर्गे अपि उक्तं, सर्वाणि स्त्रीलिङ्गप्रातिपदिकानि स्त्रीप्रत्ययान्तानि न सन्ति। गोपाः इति एकम् उदाहरणम् अस्माभिः दृष्टं, ग्रामणीः इति अपरम् उदाहरणं दृष्टम्। अतः कानिचन अस्त्रीप्रत्ययान्तप्रातिपदिकानि अपि सन्ति। तत्र टाप् डाप् चाप् ङीप् ङीष् ङीन् इत्यादिकः कश्चन स्त्रीप्रत्ययः न वर्तते। एतानि अस्त्रीप्रत्ययान्तप्रातिपदिकानि द्विप्रकारकाणि, फर्दर क्लासिफाइड इन्टू टू पार्ट्स, द्विप्रकारकाणि। कृत् प्रत्ययान्त स्त्रीलिंग प्रातिपदिकानि। एतानि कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञां प्राप्नुवन्ति। सो कृत् प्रत्ययान्त प्रातिपदिकानि। मति इति अस्ति, मन धातोः क्तिन् प्रत्यये कृते मति शब्दः सिद्ध्यति। तन्ति इति अस्ति, तन इति धातोः क्तिच् प्रत्यये कृते तन्ति इति शब्दः सिद्ध्यति। एतानि कृत् प्रत्ययान्त प्रातिपदिकानि सन्ति। तथा च उणादि प्रत्ययान्त प्रातिपदिकानि। एतानि उणादि प्रत्ययस्य योजनेन सिद्ध्यन्ति। लक्ष्मी इति शब्दः यस्तने पाठे दृष्टः, मातृ इति मान धातोः तृच् प्रत्यये कृते सिद्ध्यति। एतानि उणादि प्रत्ययान्त प्रातिपदिकानि सन्ति। अनेन प्रकारेण स्त्रीलिंग प्रातिपदिकानि द्विप्रकारकाणि। स्त्री प्रत्ययान्तानि, तत्र टाप् डाप् चाप् इति प्रत्ययः भवेत्, नो चेत् अस्त्री प्रत्ययान्तानि, तत्र विशिष्टः स्त्री प्रत्ययः नास्ति, परन्तु कश्चन अन्यः प्रत्ययः अस्ति। कः प्रत्ययः इति चेत् सः कृत् प्रत्ययः भवितुम् अर्हति, नो चेत् सः उणादि प्रत्ययः भवितुम् अर्हति। अनेन प्रकारेण स्त्रीलिंग प्रातिपदिकानि द्विप्रकारकाणि सन्ति। इदानीम् अग्रे कश्चन विशेषः, अग्रे यद् मया इदानीम् उच्यते तत् प्रायेण नूतनं स्यात्। शृण्वन्तु। संस्कृतव्याकरणे भाषितपुंस्कम् इति काचित् संज्ञा विद्यते। वस्तुतः भाषितपुंस्कम् इति अष्टाध्याय्यां पाठिता संज्ञा नास्ति। यथा प्रथमा द्वितीया तृतीया एताः संज्ञाः अष्टाध्याय्यां पाठिताः न, तथैव भाषितपुंस्कम् इति संज्ञा अपि अष्टाध्याय्यां पाठिता नास्ति, परन्तु पूर्वाचार्याणां ग्रन्थात् पाणिनिना इयं संज्ञा उद्धृता, अस्याः च प्रयोगः स्वस्य सूत्रेषु अपि कृतः अस्ति। किं नाम भाषितपुंस्कम् इति चेत्
पे क्लोज अटेंशन, यत् प्रातिपदिकम समाने अर्थे एव पुल्लिंग स्त्रीलिंगयोः प्रयुज्यते, नो चेत् पुल्लिंग नपुंसकलिंगयोः प्रयुज्यते, तत् भाषितपुंस्कम्। इत्युक्ते तत्र लिङ्गानुशासनं पश्यामश्चेत् अन्ते मया यदुक्तं पुल्लिङ्ग-स्त्रीलिङ्गाधिकारः, स्त्री-पुंसाधिकारः इत्युक्ते तत् प्रातिपदिकं स्त्रीलिङ्गे अपि प्रयुज्यते, पुल्लिङ्गे अपि प्रयुज्यते। एवमेव अनन्तरम् अस्माभिः दृष्टः पुल्लिङ्ग-नपुंसकलिङ्गाधिकारः, तदेव प्रातिपदिकं पुल्लिङ्गे अपि प्रयुज्यते, नपुंसकलिङ्गे अपि प्रयुज्यते। एतादृशं यत् प्रातिपदिकं पुल्लिङ्गे स्त्रीलिङ्गे च प्रयोक्तुं शक्यं, तथा च पुल्लिङ्गे नपुंसकलिङ्गे च प्रयोक्तुं शक्यं, तत् भाषितपुंस्कं नाम्ना ज्ञायते। अस्य शब्दस्य कः अर्थः? भाषितम् इत्युक्ते उक्तं, टोल्ड। पुंस्कम् इत्युक्ते पुल्लिङ्गत्वम्। इत्युक्ते अन्यद् लिङ्गम् उक्तं, पुल्लिङ्गम् अपि उक्तम्। इत्युक्ते नपुंसकलिङ्गम् उक्तं, पुल्लिङ्गम् अपि उक्तम्, अथवा स्त्रीलिङ्गम् उक्तं, पुल्लिङ्गम् अपि उक्तम्। अनेन प्रकारेण अन्यद् लिङ्गम् उक्तं, पुल्लिङ्गम् अपि उक्तं, सः शब्दः भाषितपुंस्कः। संस्कृते केवलं स्त्रीलिङ्ग तथा नपुंसकलिङ्गयोः प्रयोगः भवति एतादृशानि प्रातिपदिकानि न सन्ति। द प्रातिपदिकास् आर ऑफ वेरियस टाइप्स, केवलं पुल्लिङ्गे, केवलं स्त्रीलिङ्गे, केवलं नपुंसकलिङ्गे इति अस्ति। नो चेत् पुल्लिङ्ग स्त्रीलिङ्गयोः अस्ति, पुल्लिङ्ग नपुंसकलिङ्गयोः अस्ति, स्त्रीलिङ्ग नपुंसकलिङ्गयोः प्रातिपदिकं प्रातिपदिकानि न सन्ति। नो चेत् पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग सर्वत्र विद्यमानानि प्रातिपदिकानि, यथा लघु अस्ति, गुरु अस्ति, एतानि सन्ति। एतानि अपि भाषितपुंस्कानि एव। त्रिषु अपि लिङ्गेषु विद्यमानानि प्रातिपदिकानि अपि अवश्यं भाषितपुंस्कानि। किमर्थमिति चेत् तत्र अन्येन लिङ्गेन सह पुल्लिङ्गम् उक्तम्। अतः भाषितपुंस्कम् इत्यस्य कः अर्थः? केनचित् अन्येन लिङ्गेन सह तस्मिन्नेव अर्थे पुल्लिङ्गस्य प्रयोगः अपि अनुमन्यते। किम् उदाहरणं? दिवस इति प्रातिपदिकमस्ति, सः दिवसः इति अपि उचितं, तत् दिवसम् इति अपि उचितं। नपुंसकलिङ्गे पुल्लिङ्गे च प्रयोगः अनुमन्यते, अतः इदं भाषितपुंस्कं प्रातिपदिकम्। मृत्यु इदानीमेव अस्माभिः उदाहरणं दृष्टं, पुल्लिङ्गे अपि अस्ति, स्त्रीलिङ्गे अपि अस्ति, अतः इदं भाषितपुंस्कस्य उदाहरणम्। सर्वाणि विशेषणानि त्रिषु लिङ्गेषु प्रयुक्तुं शक्यानि, अतः सर्वाणि एतानि भाषितपुंस्कानि। उन्नत, उन्नता, उन्नत, तत्र स्त्री प्रत्ययः अग्रे विधीयते, तत्र दोषः नास्ति। इत्युक्ते उन्नत इति तादृशम् एव शब्दस्वरूपं स्त्रीलिङ्गे नास्ति। तत्र स्त्रीवाचके प्रत्यये कृते उन्नता इति रूपं दृश्यते, तत्र दोषः नास्ति। मूलं प्रातिपदिकं तत्र उन्नत इत्येव, तद् समाने अर्थे एव प्रयुक्तं स्यात्। अतः उन्नत, दीर्घ, शुक्ल, पटु, तनु सर्वाणि विशेषणानि यानि त्रिषु अपि लिङ्गेषु प्रयुज्यन्ते तानि भाषितपुंस्कानि सन्ति। एवमेव कानिचन कृदन्तप्रातिपदिकानि अपि भाषितपुंस्कानि सन्ति। पठितवत् इति, सः पठितवान्, सा पठितवती, तत् पठितवत् त्रिषु अपि लिङ्गेषु प्रयुज्यन्ते। पठितः, पठिता, पठितं, पठत् शत्रुप्रत्ययः, पठ्यमानः कर्मणि शानच्, ग्रामणी यथा मया पूर्वमुक्तं, ग्रामं नयति सः पुरुषः, ग्रामणीः, ग्रामं नयति सा स्त्री, ग्रामणीः, उभयत्र ग्रामणी इति शब्दः प्रयुज्यते। अतः एतानि प्रातिपदिकानि भाषितपुंस्कानि सन्ति। कानिचन प्रत्युदाहरणानि पश्यामः, निगेटेड एग्जाम्पल्स और नॉन एग्जाम्पल्स। प्रत्युदाहरणानि, वृक्ष इति प्रातिपदिकं केवलं पुल्लिङ्गे प्रयुज्यते, वृक्षा इति शब्दः नास्ति, वृक्षम् इति प्रातिपदिकं नास्ति, इत्युक्ते वृक्ष इति नपुंसकलिङ्गे प्रयोगः न दृश्यते, अतः अयं भाषितपुंस्कशब्दः न। खट्वा, खट्वा इत्युक्ते बेड्। खट्वा इति शब्दः यद्यपि टाप प्रत्ययान्तः अस्ति, खट्व प्लस टाप इज इक्वल टू खट्वा, तथापि टाप प्रत्ययं विना खट्व इति शब्दः भाषायां नास्ति। खट्वा इति शब्दः कथं सिद्ध्यति इति चेत्, खट् इति धातुः, तदनन्तरं कुवन् इति कश्चन उणादिप्रत्ययः, तदनन्तरं नित्यरूपेण तत्र टाप् प्रत्ययः। नित्य मीन्स् कंपल्सरी, यू कैनॉट स्टॉप जस्ट बाय सेइंग खट प्लस क्वन, तत्र टाप् प्रत्ययः अपि अवश्यं भवेत्। अनेन प्रकारेण खट प्लस क्वन प्लस टाप् इति कृते खट्वा इति शब्दः सिद्ध्यति। अत्र पुल्लिङ्गवाचकः शब्दः नास्ति,
अतः अत्र भाषितपुंस्कत्वं नास्ति, अतः अयं भाषितपुंस्कः शब्दः न परिगण्यते। कानिचन विशेषानि उदाहरणानि पश्यामः। द्रोण इति शब्दः अस्ति। अयं पुल्लिङ्गे द्रोण इत्यस्मिन् रूपेण अनेन रूपेण प्रयुज्यते, स्त्रीलिङ्गे द्रोणी इति रूपेण प्रयुज्यते। इत्युक्ते द्वयोः अपि लिङ्गयोः प्रयोगः अस्ति, परन्तु पुल्लिङ्गे द्रोण इति शब्दः परिमाणरूपेण प्रयुज्यते। वन द्रोण इज 32 kgs इन दोज डेज, परंतु स्त्रीलिंगे नीत् प्रत्यये कृते द्रोणी इति यः शब्दः सिद्ध्यति सः परिमाणरूपेण न प्रयुज्यते, अपि तु कस्यचन वृक्षस्य निर्देशार्थं प्रयुज्यते। इट इज एब्सोल्युटली एन ऑल टुगेदर डिफरेंट वर्ड यूज्ड टू इंडिकेट नेम ऑफ अ ट्री। अतः पुल्लिंगे शब्दः अस्ति, स्त्रीलिंगे शब्दः अस्ति, परन्तु अर्थः पूर्णरूपेण भिन्नः। अतः अत्र अस्य भाषितपुंस्कम् इति संज्ञा न वर्तते। पुनरेकवारं स्मारयामि यत् प्रातिपदिकं समाने एव अर्थे पुल्लिंग स्त्रीलिंगयोः पुल्लिंग नपुंसकलिंगयोः वा प्रयोक्तुं शक्यं, तदेव भाषितपुंस्कम् इति नाम्ना स्वीकर्तव्यम्। एवमेव पीलू इति शब्दः अस्ति। पीलू इति कस्यचन वृक्षस्य नाम। पीलू इति प्रातिपदिकं पुल्लिंगे कस्यचन वृक्षस्य नामरूपेण प्रयुज्यते। इदं प्रातिपदिकं नपुंसकलिंगे अपि प्रयुज्यते, तत् पीलु, परन्तु तत्र नपुंसकलिंगे तस्यैव वृक्षस्य फलस्य निर्देशार्थं प्रयुज्यते। पुल्लिंगे प्रयोगः क्रियते चेत् वृक्षस्य नाम, नपुंसकलिंगे प्रयोगः क्रियते चेत् तस्य वृक्षस्य फलस्य नाम। अतः उभयत्र अर्थः भिन्नः, अर्थभिन्नत्वात् अत्रापि भाषितपुंस्कम् इति संज्ञा नास्ति। अनेन प्रकारेण अत्र भाषितपुंस्कम् इति विशिष्टः प्रातिपदिकानां गणः विद्यते। अत्र सुबन्तप्रक्रियायां कानिचन सूत्राणि विशेषरूपेण भाषितपुंस्कप्रातिपदिकानां कृते निर्मितानि सन्ति। तृतीयादिषु भाषितपुंस्कं पुमद्गालवस्य इति एकं सूत्रम् अस्माभिः अग्रे अध्येतव्यं। तदर्थम् इयं पीठिका मया अत्र उक्ता। प्रश्नाः सन्ति चेत् इदानीं पृच्छन्तु, नो चेत् अग्रे गच्छामः। अग्रे गच्छामः। तदनन्तरम् अविशिष्टलिङ्गप्रातिपदिकानि इति अपि लिङ्गानुशासने कश्चन अन्यः अन्ते भेदः अस्ति। अविशिष्टलिङ्ग इति तत्र अधिकारः। किं नाम अविशिष्टलिङ्गम् इति चेत् येषां प्रातिपदिकानां विशिष्टं लिङ्गं न वर्तते। स्पेसिफिकली पुल्लिङ्गे अस्ति, स्त्रीलिङ्गे अस्ति, नपुंसकलिङ्गे अस्ति, पुल्लिङ्ग स्त्रीलिङ्गयोः अस्ति इति वक्तुं न शक्यते। विशिष्टं लिङ्गं न वर्तते, तानि अविशिष्टलिङ्गवाचकप्रातिपदिकानि। एतानि अग्रे द्विप्रकारकाणि सन्ति। प्रथमं तु अलिङ्गप्रातिपदिकानि। कानिचन प्रातिपदिकानि सन्ति येषां लिङ्गमेव नास्ति, अलिङ्गप्रातिपदिकानि। अत्र अर्थद्वयं भवितुमर्हति। तानि प्रातिपदिकानि येषां किमपि लिङ्गं नास्ति, अथवा त्रिषु लिङ्गेषु सर्वत्र समानानि एव रूपाणि भवन्ति। So either there is no concept of linga, or even if there is a concept of linga, all the forms in all the lingas, all the forms in the sense corresponding forms, say prathama bahuvachanam in all the lingas is identical, saptami dvivachanam in all the lingas is identical. सर्वेषु अपि लिङ्गेषु सर्वाणि रूपाणि, सर्वाणि इत्युक्ते तत्र तत्र स्थितानि रूपाणि समानानि एव। अतः तत्र लिङ्गस्य चिन्तनं नावश्यकम्। अतः तानि प्रातिपदिकानि येषां किमपि लिङ्गं नास्ति, नो चेत् येषां सन्दर्भेण लिङ्गस्य चिन्तनमेव नावश्यकं, तानि अलिङ्गप्रातिपदिकानि नाम्ना ज्ञायन्ते। एतादृशानि अलिङ्गप्रातिपदिकानि कानि? सर्वाणि अव्ययानि। च, विना, अपि, सः, एतानि सर्वाणि अव्ययानि, एतेषां लिङ्गमेव नास्ति। तत्र पुल्लिङ्गं स्त्रीलिङ्गं नपुंसकलिङ्गम् इति भेदः न सम्भवति। युष्मद् इति सर्वनाम, अस्मद् इति सर्वनाम, त्वम् इति प्रयोगः पुरुषार्थं पुरुषस्य निर्देशार्थं स्त्रियाः अपि निर्देशार्थं कर्तुं शक्यः। अतः युष्मद् अस्मद् इति सर्वनामशब्दौ अलिङ्गप्रातिपदिके स्तः। एतयोः विशिष्टं लिङ्गं न वर्तते, किमपि लिङ्गं नास्ति। षट् सम्यकाः शब्दाः यथा मया पूर्वस्मिन् वर्गे उक्तं, पञ्चन्, शश, सप्तम्, एतेषां त्रिषु लिङ्गेषु सर्वत्र समानानि एव रूपाणि भवन्ति। इत्युक्ते पुल्लिङ्गे पञ्चन् शब्दस्य यद् रूपं प्रथमा बहुवचनस्य तदेव स्त्रीलिङ्गे तदेव नपुंसकलिङ्गे। एवमेव सप्तन् शब्दस्य तृतीया बहुवचने त्रिषु लिङ्गेषु समानं रूपम्। अतः एतानि अपि
अलिङ्गप्रातिपदिकानि इति नाम्ना ज्ञायन्ते। एतानि यानि प्रातिपदिकानि तेषां विषये नपुंसकलिङ्गे जस् प्रत्ययस्य षि आदेशः न भवति इति मया ह्यस्तनवर्गे पाठितम्। इत्युक्ते यत्र नपुंसकलिङ्गम् इति विशेषरूपेण वक्तुमेव न शक्यते तत्र जस् तथा शस् इति प्रत्ययस्य षि आदेशः न भवति। परन्तु यत्र विशेषरूपेण नपुंसकलिङ्गम् इति वक्तुं शक्यते तत्र अवश्यं जस् तथा शस् प्रत्ययोः षि आदेशः भवति इति मया ह्यस्तनपाठस्य अन्ते यदुक्तं तस्य सम्पूर्णरूपेण अर्थः इदानीं प्रायेण भवद्भिः अवगन्तुं शक्यः। एतानि सर्वाणि अलिङ्गप्रातिपदिकानि। तदनन्तरं द्वितीयः गणः अविशिष्टलिङ्गवाचकानि इत्यत्र विद्यमानः द्वितीयः गणः सर्वलिङ्गप्रातिपदिकानि। इत्युक्ते विशेषणानि यथा अस्माभिः दृष्टं गुरु लघु पटु तनु शुक्ल कृष्ण एतानि सर्वेषु अपि लिङ्गेषु प्रयोक्तुं शक्यानि। तत्र विशिष्टं लिङ्गं नास्ति। अतः अविशिष्टलिङ्ग इत्यस्य अर्थद्वयं किमपि लिङ्गं नास्ति नो चेत् विशिष्टं लिङ्गं नास्ति। एतानि सर्वाणि द्वितीये गणे विद्यमानानि प्रातिपदिकानि येषां विशिष्टं लिङ्गं नास्ति तानि सर्वलिङ्गप्रातिपदिकानि नो चेत् परवल्लिङ्गप्रातिपदिकानि। परवत् लिङ्गम् इत्युक्ते तदनन्तरं यद् विशेष्यं विद्यते तत्सदृशम् अत्र लिङ्गस्य प्रयोगः क्रियते। परवत् लिङ्गं, परम् इत्युक्ते अनन्तरं। यथा कृष्ण इति शब्दात् अनन्तरं पुल्लिङ्गवाचकः शब्दः विद्यते चेत् कृष्णः अश्वः। स्त्रीलिङ्गवाचकः शब्दः विद्यते चेत् कृष्णा नदी इति रूपेण तत्र लिङ्गे परिवर्तनं भवति। अतः परवल्लिङ्गप्रातिपदिकानि नो चेत् सर्वलिङ्गप्रातिपदिकानि। एतानि प्रातिपदिकानि येषां त्रिषु अपि लिङ्गेषु प्रयोगः सम्भवति तथा च विशेष्यं दृष्ट्वा अग्रे विद्यमानं शब्दं दृष्ट्वा उचिते लिङ्गे तेषां प्रयोगः क्रियते। सर्वाणि विशेषणानि अत्र सन्ति। बहूनि कृदन्तानि अपि अत्र सन्ति। सर्वे सर्वनामशब्दाः सर्व तद् एतद् अन्य एते सर्वे शब्दाः अत्र सन्ति। एतेषां शब्दानां पृथक् पृथक् लिङ्गमस्ति। इत्युक्ते पुल्लिङ्गे प्रयोगः स्त्रीलिङ्गे प्रयोगः नपुंसकलिङ्गे अपि प्रयोगः। एतानि सर्वाणि भाषितपुंस्कानि अपि सन्ति यतोहि अन्येन लिङ्गेन सह पुल्लिङ्गे प्रयोगः। परन्तु तत्र त्रिषु अपि लिङ्गेषु व्यवहारः। अतः एतेषां परिगणनम् अविशिष्टलिङ्गवाचकप्रातिपदिकानि इत्यस्मिन् एव गणे क्रियते। अतः अत्र लिङ्गानुशासने अपि अविशिष्टं लिङ्गम् इत्यत्र क्रमेण उक्ताः सन्ति एते विषयाः। अव्ययं युष्मद् कति युष्मदा इत्युक्ते कति युष्मद् अस्मद् श्रान्ता संख्या एंड देन ही सेज शिष्टाः परवत परवल्लिङ्गवाचकानि प्रातिपदिकानि तत्र गुणवाचकानि प्रातिपदिकानि शुक्लः कृष्णः एंड सो ऑन। कृत्याः इत्युक्ते तव्यत् अनीयर्वाचकाः शब्दाः सर्वनामानि एतानि सर्वाणि परवल्लिङ्गप्रातिपदिकानि सन्ति। अनेन प्रकारेण अविशिष्टलिङ्गप्रातिपदिकानि द्विप्रकारकाणि अलिङ्गप्रातिपदिकानि तथा च परवल्लिङ्गप्रातिपदिकानि नो चेत् सर्वलिङ्गप्रातिपदिकानि। एतत् सर्वं प्रातिपदिकानां परिगणनं मया यत् क्रियमाणम् अस्ति तत् सर्वम् अग्रे अग्रिमात् वर्गात् आरभ्य पुनः पुनः अस्माभिः प्रयोक्तव्यम्। इत्युक्ते मया नित्यम् अग्रे उच्यते भाषितपुंस्कानां विषये इदं सूत्रं नो चेत् अव्ययानां विषये इदं सूत्रं नो चेत् सर्वनामशब्दानां विषये इदं सूत्रं। तत्र एताः सर्वाः व्याख्याः अस्माकं मनसि सम्यक् रूपेण स्युः। अतः मया अस्मिन् वर्गे एतेषाम् अत्र परिगणनं कृतं वर्तते। अग्रे गच्छामः। इदानीम् अव्ययानां विषये इतोपि किञ्चित् विस्तरेण अस्माभिः अध्येतव्यमस्ति। अतः अलिङ्गप्रातिपदिकेषु अव्ययानि इति यः गणः तस्य विषयस्य अध्ययनं किञ्चित् विस्तरेण कुर्मः। कानिचन प्रातिपदिकानि अव्ययसंज्ञकानि सन्ति। एतानि सर्वाणि अलिङ्गवाचकप्रातिपदिकानि च विना अपि इति एतेषां लिङ्गमेव नास्ति अलिङ्गवाचकप्रातिपदिकानि। किं नाम अव्ययम्? न विद्यते व्ययः। अव्ययः न विद्यते व्ययः। व्ययः इत्युक्ते परिवर्तनं यस्य परिवर्तनं न भवति। किं नाम परिवर्तनं न भवति इत्यनेन तानि प्रातिपदिकानि येषु प्रत्यययोजनेन परिवर्तनं न भवति। प्रत्ययः युज्यते चेत् इत्युक्ते सुप् प्रत्ययः युज्यते चेदपि किमपि परिवर्तनं न भवति। रामशब्दात् सुप्रत्यये कृते रामः इति परिवर्तनं भवति। रामशब्दात् औ प्रत्यये कृते रामौ इति परिवर्तनं भवति। परन्तु केचन शब्दाः सन्ति च इत्यत्र सु औजस् किमपि योजयामश्चेदपि च इत्येव तिष्ठति।
अतः तत्र परिवर्तनं न भवति। इत्युक्ते तेषां विभक्तिरूपाणि न भवन्ति इत्युक्ते समानानि भवन्ति इत्यपि वक्तुं शक्यन्ते, न भवन्ति इत्यपि वक्तुं शक्यते। तानि सर्वाणि अव्ययसंज्ञकानि प्रातिपदिकानि सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्न व्येति परिवर्तनं यस्य भवति तद् अव्ययं नाम्ना ज्ञायते। अयं श्लोकः तु सुप्रसिद्धः। अत्र उदाहरणमस्ति रामः लक्ष्मणः च। प्रथमायां शब्दद्वयमस्ति च इति प्रयुक्तं। रामेण लक्ष्मणेन च। तृतीयायाम् अस्ति तथापि च इति प्रयुक्तं। रामस्य लक्ष्मणस्य च। षष्ठ्यामस्ति तथापि च इति प्रयुक्तं। प्रत्येकं गृहं प्रत्येकं गृहाय प्रत्येकं गृहस्य। अनेन प्रकारेण च सः अपि विना उच्चैः पुनर् इत्येतानि अव्ययानि सन्ति। इदानीं कश्चन विशेषः परिवर्तनं न भवति इत्युक्ते विभक्तिरूपाणि न भवन्ति इति अर्थः अस्ति। पुनर् इत्यस्य सन्धिकार्ये तु परिवर्तनं भवति। यथा पुनर् रमते इत्यत्र पुनारमते इति भवति। नो चेत् उच्चैः इत्यत्र सकारस्य विसर्गः, विसर्गस्य अग्रे अन्यानि परिवर्तनानि भवितुं सम्भवन्ति। अनेनैव प्रकारेण अन्येषामपि अव्ययानां सन्धिकार्ये ससजुषोरुः नो चेत् नाट् अतोरुः ससजुषोरुः इत्यादिभिः भिन्नैः रोरि इत्यादिभिः भिन्नैः सूत्रैः किञ्चित् परिवर्तनं सम्भवति। तादृशं परिवर्तनम् अत्र अस्माभिः नोक्तं। परिवर्तनम् इत्युक्ते विभक्तिरूपाणि न भवन्ति इति आशयः। अन्यत्र तु परिवर्तनम् अवश्यं भवति। सन्धिकार्ये यथा पुनारमते इत्यत्र परिवर्तनम् अवश्यं भवति। उच्चैर्वदति सकारस्य विसर्गः सकारस्य तत्र ससजुषो इति रेफे कृते उच्चैर्वदति इति अपि भवितुमर्हति। तादृशं परिवर्तनं तु अवश्यं सम्भवति। तस्य अत्र चिन्तनम् अस्माभिः न कृतम्। इदानीम् अव्ययानां विषये किञ्चित् वदामि। अष्टाध्याय्याम् अव्ययानां परिगणनं पञ्चसु सूत्रेषु मिलित्वा कृतमस्ति। In the entire Ashtadhyayi, only 5 sutras for avyayas. 137, I think. 1137 स्वरादिनिपातम अव्ययम तद्धितश्चा सर्वविभक्तिः कृन्मे जन्तः क्त्वातोसुन् कसुनः अव्ययी भावश्च। एतानि पञ्चसूत्राणि प्रथमाध्यायस्य प्रथमे पादे एव वर्तन्ते। एतानि सूत्राणि अव्ययप्रकरणस्य सूत्राणि सन्ति। एतैः सूत्रैः अव्ययानां निर्देशः क्रियते। एतेषु सूत्रेषु विद्यमानं प्रथमं सूत्रं स्वरादिनिपातम् अव्ययम् इति मुख्यतमं सूत्रम्। अस्यैव अध्ययनम् अत्र अस्माभिः अस्मिन् वर्गे क्रियमाणमस्ति, करिष्यते। अन्येषां चतुर्णां सूत्राणाम् अध्ययनम् इदानीं नापेक्षितम्। अतः तत्र प्रथमं सूत्रं स्वरादिनिपातम् अव्ययम्। अस्य सूत्रस्य कः अर्थः? स्वरादिगणस्य शब्दाः तथा च निपातसंज्ञकाः शब्दाः अव्ययसंज्ञकाः भवन्ति। इत्युक्ते किं नाम अव्ययम् इति चेत् द्विप्रकारकाः शब्दाः अव्ययसंज्ञकाः। प्रथमं तु स्वरादिगणस्य शब्दाः। गणपाठे स्वरादिगणः इत्याख्यः कश्चन गणः अस्ति। You can see it on the screen, right? हाँ, स्वरादिहि इति कश्चन गणः अस्ति। स्वर, अंतर, प्रातर, पुनर्, सनुतर, उच्चैस्, नीचैस् एतानि सर्वाणि शब्दस्वरूपाणि अत्र स्वरादिगणे सन्ति। अयं स्वरादिगणः 170 वर्ड्स अप्रोक्सिमेटली अयम् आकृतिगणः अस्ति। इत्युक्ते शिष्टानां अनुमतिं स्वीकृत्य अग्रे अपि अन्ये शब्दाः अत्र भवितुम् अर्हन्ति। अयम् आकृतिगणः अस्ति। अस्मिन् गणे विद्यमानाः सर्वेपि शब्दाः अव्ययसंज्ञकाः सन्ति। अस्माभिः केचन परिचिताः शब्दाः अत्र दृष्टाः। अत्र शनैः अस्ति, ऋते अस्ति, पुनः अस्ति, प्रातः, उच्चैः नीचैः, पृथक्, ह्यः, श्वः, रात्रौ, सायं, अंतरा, बहिः, तूष्णीं बहवः परिचिताः शब्दाः अत्र स्वरादिगणे परिगणिताः सन्ति। एते सर्वे अपि अव्ययसंज्ञकशब्दाः सन्ति इति प्रथमः वर्गः। द्विप्रकारकाः शब्दाः अव्ययसंज्ञकाः। स्वरादिगणस्य शब्दः इति प्रथमः प्रकारः। द्वितीयः प्रकारः निपातसंज्ञकाः शब्दाः। अस्माकं वर्गे पूर्वं निपातन इति कश्चन शब्दः मया पाठितः आसीत्।
सिद्धप्रक्रियस्य निर्देशः निपातन इत्युक्ते निपातन इति सः शब्दः यस्य प्रक्रियां विना एव रूपं पाणिनिना दत्तम् अस्ति। आगवीनः इत्येते भिन्नाः शब्दाः अस्माभिः तत्र उदाहरणरूपेण दृष्टाः। सः शब्दः निपातन इति। अत्र किमुच्यते? निपात इति। कंप्लीटली डिफरेंट, कोऽपि संबन्धः नास्ति। जस्ट लाइक द वे सर्वनाम स्थान हैज नथिंग टू डू विथ सर्वनाम, एवमेव निपातन हैज नथिंग टू डू विथ निपात। Why Panini creates confusing words like this, I don't know. परंतु निपात इति कश्चन विशिष्टः काचित् विशिष्टा संज्ञा अष्टाध्याय्यां विद्यते, कश्चन विशिष्टः अधिकारः अष्टाध्याय्याम् अस्ति। अस्मिन् अधिकारे विद्यमानाः शब्दाः निपातः इति संज्ञया ज्ञायन्ते। तत्र प्रथमाध्यायस्य चतुर्थे पादे प्राग्रीश्वरान्निपाताः इति अधिकारः अस्ति। इदम् अधिकारसूत्रम् अस्मात् सूत्रात् आरभ्य अग्रे 1497 इति सूत्रपर्यन्तं निपातसंज्ञकाः पाठ्यन्ते। इत्युक्ते बहूनि सूत्राणि सन्ति। चादयो सत्वे प्रादयः उपसर्गा क्रियायोगे गतिश्च ऊर्यादिचुडाचश्च अनुकरणं चानिति परम्। एतेषु सर्वेषु सूत्रेषु मिलित्वा निपातसंज्ञकाः शब्दाः पाठिताः सन्ति। एतानि सर्वाणि सूत्राणि किमर्थम् आवश्यकानि? एकं गणमेव स्वीकृत्य अयं निपातानां गणः इति किमर्थं नोक्तम् इति प्रश्ने कृते स्वरादिसदृशम् अत्र सुलभरूपेण निपातशब्दस्य व्याख्याना अस्ति। भिन्ने भिन्नानां शब्दानां विशिष्टेषु अर्थेषु एव तत्र निपातसंज्ञा वक्तव्या। अतः केवलं तत्र गणे स्थाप्यन्ते चेत् सः शब्दः सर्वेषु अर्थेषु निपातसंज्ञकः स्यात्, तथा न इष्यते। विशिष्टे अर्थे एव निपातसंज्ञा। यथा इदं भूषणेलं 1464 भूषणेलम् इति सूत्रं स्वीकुर्मश्चेत् भूषणम् अस्मिन् अर्थे प्रयुक्तः अलम् इति शब्दः क्रियायाः उपस्थितौ निपातसंज्ञकः भवति। फॉरगेट अबाउट गति, निपातसंज्ञकः भवति। अतः अत्र अलम् इति शब्दस्य विशेषरूपेण विशिष्टे स्थले निपातसंज्ञा कृता अस्ति। अनेनैव प्रकारेण gati, there is a reason why gati is written over. I don't want you to get confused. This is definitely a nipata. Additional samya called gati is given. We don't need to worry about it. So I'm not confused. I'm not teaching you incorrect. What is written on the website is also correct. What I'm teaching is also correct. Two different samyas are being given for different reasons. Tatra gati samyam idanim त्यजामः. केवलं निपात अत्र अधिकारः अस्ति। निपात अत्र निपात संज्ञायाः विषये प्रायेण मया अत्र निपातस्य विषये कुत्रचित् लिखितमपि स्यात्. Let me see if I have written anything over here. No, I don't think I have written over here. Anyway, परन्तु अत्र अस्ति किल संज्ञासूत्रं निपातसंज्ञा। अतः अत्र निपातपि संज्ञा विधीयते. It's right in front. अतः अत्र अलम् इति शब्दस्य विशिष्टे अर्थे निपातसंज्ञा भवति। अनेनैव प्रकारेण भिन्नानां शब्दानां विशिष्टेषु अर्थेषु निपातसंज्ञा भवति। अतः एतानि सर्वाणि पृथक् पृथक् सूत्राणि कृतानि वर्तन्ते। अतः किं नाम निपातः इति चेत् अष्टाध्याय्यां 1456 प्राग्रीश्वरान्निपाताः इति कश्चन अधिकारः विद्यते। अस्य अधिकारस्य व्याप्तिः 1497, सो ऑलमोस्ट 40 सूत्रास् 1497 अधिरीश्वरे इति यावत् अस्ति। अस्मिन् अधिकारे उक्तानां प्रातिपदिकानां निपातः इति संज्ञा भवति इति अस्य अधिकारस्य आशयः। इदानीं पश्यामः अस्मिन् अधिकारे चादयो सत्वे इति एकं सूत्रमस्ति, प्रादयः इति अपरं सूत्रमस्ति, उपसर्गाः क्रियायोगे इति तृतीयं सूत्रमस्ति। एतानि त्रीणि बहुमुख्यानि सूत्राणि सन्ति। अनन्तरमपि गतिश्च ऊर्यादिचुडाचश्च अनुकरणं चानिति परमिति बहूनि सूत्राणि सन्ति। परन्तु मुख्यानि अस्य अधिकारस्य सूत्राणि कानि इति चेत् चादयो सत्वे प्रादयः उपसर्गाः क्रियायोगे। अतः एतेषां त्रयाणामपि सूत्राणाम् अत्र इदानीम् अस्माकम् अभ्यासक्रमे अध्ययनम् अस्माभिः क्रियते। अतः किञ्चित् संक्षेपेण आदौ पश्यामः।
अत्र अस्मिन् अधिकारे विद्यमानं प्रथमं सूत्रमस्ति क्षादयो सत्वे। कः अर्थः अस्य सूत्रस्य? क्षादिगणः इति गणः अत्र अस्मिन् सूत्रे निर्दिष्टः अस्ति। यथा तत्र पूर्वं स्वरादिगणः इति गणः अत्र, तथैव तदनन्तरमेव विद्यमानः चादिगणः इति अपरः गणः। च, वाह, अह, एव, एवं, नूनं, शश्वत्, युगपत्, भूयस् एते सर्वे शब्दाः चादिगणे विद्यन्ते। अयमपि स्वरादिसदृशः आकृतिगणः एव। अयं चादिगणः अस्मिन् चादिगणे विद्यमानाः शब्दाः अस्मिन् चादिगणे विद्यमानाः शब्दाः निपातसंज्ञकाः सन्ति। अतः चादयः इत्युक्ते चादिगणे विद्यमानाः शब्दाः निपातसंज्ञकाः सन्ति। निपातसंज्ञकाः सन्ति, अतः अव्ययसंज्ञकाः अपि सन्ति। इट्स् अ चेन्। आदौ चादिगणे अस्ति, अतः चादयः इति नाम तस्य गणस्य, इत्युक्ते चादयः इति नाम्ना एते शब्दाः ज्ञायन्ते, अपि च निपात इति अपि नाम्ना ज्ञायन्ते। अस्य अधिकारस्य अग्रिमं सूत्रम् अस्ति। Let me close these other tabs. Give me 1 minute. I'm getting confused with so many tabs. अस्य अधिकारस्य अग्रिमं सूत्रमस्ति चादयो सत्वे इति अस्माभिः दृष्टम्। अस्य अधिकारस्य अग्रिमं सूत्रमस्ति प्रादयः। चादिसदृशः एव प्रादिगणः अपि तदनन्तरमेव गणपाठे दीयते। अत्र चादिगणः अस्ति, तस्मादनन्तरं प्रादिगणः दीयते। प्रादिगणः बहु सुप्रसिद्धः गणः। प्र, परा, अप, सम, अनु, अव, निस्, निर् एते सर्वे प्रायेण भवद्भिः उपसर्गाः नाम्ना ज्ञायन्ते, परन्तु एते उपसर्गाः इति रूपेण न स्वीकर्तव्यम्। अस्मिन् विषये इदानीमेव वदामि। एते सर्वे कस्मिन् गणे सन्ति? प्रादिः इति गणे सन्ति। प्र एंड अदर्स, प्र, परा, अपसम इत्येताः। अतः एतेषां प्रादयः इति नाम 22 शब्दाः सन्ति। अयम् आकृतिगणः नास्ति, विशिष्टाः 22 एव शब्दाः। एते प्रादयः इति नाम्ना ज्ञायन्ते। एते प्रादयः अपि निपातसंज्ञकाः। अतः प्रथमे सूत्रे चादयो सत्वे इत्यत्र चादिगणस्य शब्दाः निपातसंज्ञकाः, तदनन्तरं प्रादिगणस्य शब्दाः निपातसंज्ञकाः। इदानीं श्रूयन्ताम्। एते प्रादिगणस्य शब्दाः क्रियया सह अपि प्रयोक्तुं शक्याः, क्रियां विना अपि प्रयोक्तुं शक्याः। प्र, परा, अप, सम इत्येते शब्दाः क्रियां विना अपि प्रयोक्तुं शक्याः। यथा उपवनं, वनस्य समीपम् उपवनम् इत्यत्र उप इति शब्दः क्रियां विना प्रयुक्तः अस्ति। क्रियया सह अपि प्रयुक्तुं शक्यः। उपविशति, उपतिष्ठति, अत्र उप इति शब्दः क्रियया सह प्रयुक्तः। अनेन प्रकारेण प्रादिगणस्य शब्दाः क्रियया सह अपि प्रयोक्तुं शक्याः, क्रियां विना अपि प्रयोक्तुं शक्याः। एते शब्दाः क्रियया सह यदा प्रयुज्यते तदा एतेषाम् अग्रिमं सूत्रम् इत्युक्ते उपसर्गाः क्रियायोगे इति सूत्रेण उपसर्गः इति संज्ञा भवति। अतः प्र, परा, अपसम नित्यम् उपसर्गसंज्ञकाः सन्ति इति न। प्र, परा, अपसम इत्येते क्रियायाः संदर्भेण यदा प्रयुज्यन्ते, क्रियायाः योगे यदा प्रयुज्यन्ते, यथा उपतिष्ठति, उपविशति इत्यत्र धातोः योगे एतेषां प्रयोगः अस्ति, अत्र एते उपसर्गसंज्ञकाः। अन्यत्र यथा उपकृष्णम्, उपवनम् इत्यत्र एते उपसर्गसंज्ञकाः न सन्ति। अतः उपसर्गाः क्रियायोगे इति यद् अग्रिमं सूत्रं प्रादय इत्यस्मादनन्तरमेव सूत्रम् उपसर्गाः क्रियायोगे प्रादिगणे निर्दिष्टाः शब्दाः क्रियायाः योगे उपसर्गसंज्ञकाः सन्ति। अत्र एते पुनः निपाताः एव अवश्यं सन्ति। इत्युक्ते क्रियायाः योगे उपसर्गसंज्ञां प्राप्य एते निपाताः भवन्ति। क्रियायाः योगः नास्ति, क्रियां विना मूलरूपेण एव एते निपातसंज्ञकाः सन्ति। उभयत्र निपातसंज्ञा अस्ति एव, परन्तु एकस्मिन् स्थले उपसर्गसंज्ञा नास्ति, अपरस्मिन् स्थले उपसर्गसंज्ञा अस्ति इति भेदं दर्शयितुम् अत्र इदं तृतीयं सूत्रं मया उक्तम्। अतः प्रणमति, आगच्छति, विहरति
एतेषु शब्देषु एतेषु क्रियापदेषु वि प्र आ वि एते सर्वे उपसर्गाः सन्ति। परन्तु मनुष्याणाम् अभावः निर्मनुष्यम्, एकः अपि मनुष्यः नास्ति, निर्मनुष्यम्। कृष्णस्य समीपम् उपकृष्णम्, एकम् एकं प्रति प्रत्येकम् इत्यत्र निर उप प्रति एते उपसर्गसंज्ञकाः न सन्ति। अनेन प्रकारेण अत्र त्रीणि सूत्राणि मया संक्षेपेण उक्तानि। इदानीं सूत्राणामपि अध्ययनं कुर्मः। मूलरूपेण किं स्मर्तव्यम्? एते सर्वे इत्युक्ते चादयः, प्रादयः तथा च उपसर्गाः एते सर्वे अपि निपाताः। अन्येपि तेषु सूत्रेषु विद्यमानाः निपाताः इत्युक्ते उपसर्गाः क्रियायोगे इत्यस्माद् अनन्तरं गतिश्च ऊर्यादिच्युडाचश्च अनुकरणं चानिति परम् आदरामादरयो सदसति इत्येते सर्वे उपसर्ग इत्येते सर्वे निपातसंज्ञकाः शब्दाः एव। एते सर्वे अपि स्वरादिनिपातमव्ययम् इति सूत्रेण अव्ययसंज्ञकाः सन्ति। सो डू नॉट फॉरगेट द बेसिक पॉइंट। अस्माभिः अव्ययानाम् अध्ययनम् इदानीं क्रियमाणं वर्तते। अव्ययेषु स्वरादयः इति एकः गणः, निपाताः इति अपरः गणः। निपाताः इति अधिकारः, तत्र चादयः इति अपि निपाताः, प्रादयः इति अपि निपाताः, उपसर्गाः इति अपि निपाताः, अपि च तदनन्तरं विद्यमानेषु सूत्रेषु पाठिताः शब्दाः अपि निपाताः। एते सर्वे अन्ते अव्ययसंज्ञकाः सन्ति। इदानीं सूत्राणि झटिति पश्यामः। I have explained everything. Nothing is new. Very little new part is there. So प्राग ईश्वरान् निपाताः 1456 इदम् अधिकारसूत्रमस्ति। निपातसंज्ञायाः अधिकारसूत्रम्। अस्मिन् अधिकारे प्राग एतस्माद् अवधेयाः इत ऊर्ध्वम् अनुक्रमिष्यामः। निपातसंज्ञाः ते वेदितव्याः। इदम् अधिकारसूत्रम्। अस्य व्याप्तिः 1497 इति यावत्। सो हाउ इज द सूत्र डिफाइंड? प्राक् रीश्वरात्, nothing to do with Ishwar. Prag Rishwarat. See how beautifully Panini Maharshi defines this. Prag ityukte purvam. Rishwara. Find out the physical word Rishwara somewhere in the upcoming sutras. So, starting from Prag Rishwara Nipataha, you keep on going down, keep on going down, keep on going down till my scrolling is not complete. And then at one place, you will find a physical word called Rishwara. Anupurvi, exact spelling should be there. That is called Anupurvi. Rishwara iti Anupurvi kutra asti? Tasmat Prag. So till that point, including that and before that, all are nipatas. So atra asmin sutre Panini Maharshina अस्य अधिकारस्य समाप्तिः कुत्र भवति तदपि उक्तमस्ति। सामान्य रूपेण पाणिनि महर्षि अन्यत्र तादृशं न वदति। प्रत्ययः इति अधिकारः कुत्र समाप्यते, अङ्गस्य इति अधिकारः कुत्र समाप्यते, संहितायाम् इति अधिकारः कुत्र समाप्यते, इदं सर्वं तत्र अधिकारे नोक्तं। परन्तु अत्र कानिचन सूत्राणि सन्ति यत्र अधिकारस्य अन्तः अपि अधिकारस्य समाप्तिः अपि पाणिनि महर्षिणा उक्ता वर्तते। तत्र इदमेकं सूत्रं प्राग् रीश्वरात् निपाताः। रीश्वर इति आनुपूर्वी, आनुपूर्वी इत्युक्ते स्पेलिंग वर्णक्रमः यस्मिन् सूत्रे विद्यते तत् सूत्रं यावत् अस्य अधिकारस्य व्याप्तिः अस्ति इति दर्शयितुम् अत्र रीश्वरात् प्राक् इति प्रयोगः महर्षिणा कृतः अस्ति। सो अधिरीश्वरे इति सूत्रं यावत् पाठिताः शब्दाः निपातसंज्ञकाः, प्रादयः एंड सो ऑन इति उदाहरणानि। स्वरादि निपातम् अव्ययम् इति निपात शब्दस्य प्रयोगः दृश्यते। तत्र प्रथमं सूत्रं चादयो सत्वे। सो थ्री सूत्रास वी हैव टू स्टडी। चादयो सत्वे प्रादयः एंड उपसर्गाः क्रियायोगे। तत्र प्रथमं सूत्रं चादयो सत्वे अद्रव्यार्थाः चादयः निपातसंज्ञाः स्युः। ध्यानं दत्त्वा शृण्वन्तु। चादयः असत्वे इति अस्ति। केवलं चादयः इति नास्ति। केवलं स्वरादि इति यथा निपात स्वरादि इति केवलं स्वरादि निर्देश यथा क्रियते तथा अत्र नास्ति। चादयः असत्वे, चादिगणस्य शब्दाः असत्वे इत्युक्ते असत्ववाचके अर्थे निपातसंज्ञकाः भवन्ति। सर्वेषु अर्थेषु निपातसंज्ञकाः न भवन्ति, असत्ववाचके अर्थे एव निपातसंज्ञकाः भवन्ति।
अतः अयं गणपाठः अत्र एते सर्वे चादिगणस्य शब्दाः एते सर्वे असत्ववाचके अर्थे निपातसंज्ञकाः भवन्ति। व्हाट इज दिस असत्ववाचकः अर्थः? सत्वम इत्युक्ते ऑब्जेक्ट, द्रव्यम, द्रव्यम मीन्स नॉट मनी, सत्वम इत्युक्ते द्रव्यम इत्युक्ते फिजिकल ऑब्जेक्ट। चादिगणस्य शब्दाः, केचन शब्दाः, सर्वे न, चादिगणस्य केचन शब्दाः अनेकार्थाः सन्ति। There are words present in Chadigana which have multiple meanings. Out of those, some meanings can represent valid objects. उदाहरणं वदामि, अत्र सामान्यम् उदाहरणम् एकं वदामि आदौ। च इति प्रथमः शब्दः एव अस्ति। च इत्यस्य एकः एव अर्थः, च मीन्स् एंड इति अर्थः। अत्र ऑब्जेक्ट वस्तु किमपि न निर्दिश्यते, च इत्युक्ते एंड इति एव सामान्य अर्थः। परन्तु अत्र अस्मिन् एव गणे विद्यमानः पशु इति शब्दः अस्ति। इदं पश्यतु, पशु इति शब्दस्य अर्थद्वयं वर्तते। पशु ऑन वन हैंड ऑब्वियसली मीन्स एनिमल, प्राणी। अस्य शब्दस्य अन्यः अपि अर्थः अस्ति, सम्यक्, उचितम् इति अस्य शब्दस्य द्वितीयः अर्थः अस्ति। अत्र प्राणी, एनिमल इत्यस्मिन् अर्थे पशु इति शब्दः ऑब्जेक्ट वाचकः, द्रव्यवाचकः अस्ति। एकः पशुः, अनेके पशवः इति वक्तुं शक्यते। लिङ्गमपि अस्ति, पशोः पुल्लिङ्गं स्त्रीलिङ्गम् इति वक्तुं शक्यते। अतः द्रव्यम् इत्युक्ते सः पदार्थः यः विशिष्टसङ्ख्यया सह, विशिष्टेन लिङ्गेन सह तस्य निर्देशः कर्तुं शक्यते। व्याख्या का अस्ति? लिंग संख्यान्वितम द्रव्यम। द्रव्यम or a physical object is defined as something which can be counted and which can be assigned a gender. लिंग संख्यान्वितम द्रव्यम। यथा प्राणी, जंतुः, पशु इति शब्दः प्राणी इत्यस्मिन् अर्थे लिंगवाचकः अस्ति, संख्यावाचकः अस्ति। एतादृशे अर्थे चादिगणस्य शब्दाः निपातसंज्ञकाः न भवन्ति। सो चादिगणे विद्यमानाः ये शब्दाः अनेकार्थाः सन्ति, सर्वे शब्दाः सन्ति इति नोच्यते। ये शब्दाः अनेकार्थाः सन्ति ते सर्वे अपि केवलम् अद्रव्यवाचके अर्थे एव निपातसंज्ञकाः भवन्ति। द्रव्यवाचके अर्थे यत्र लिङ्गं नो चेत् संख्या भवितुमर्हति तत्र ते निपातसंज्ञकाः न भवन्ति। अपरमेकम् उदाहरणं, शुकम् इति शब्दः अस्ति। शुक इत्युक्ते नेम् ऑफ अ बर्ड, पक्षी इति अर्थः। अत्र शुकम् इति द्वितीया एकवचनम् अपि सम्भवति शुकशब्दस्य, नो चेत् शुकम् इत्युक्ते शीघ्रम् अपि अर्थः अस्ति। somebody is writing on the chat, नौ इति शब्दः कुत्र दृष्टः? is there a नौ word over here? no, हा नौ अत्र अस्ति किल? is this the word? नौ इति शब्दः अस्ति। अयमपि नौका इत्यस्मिन् अर्थे अयं शब्दः अत्र चादिगणे अव्यय निपातसंज्ञकः नास्ति, परन्तु द्रव्यं विहाय ये अन्ये अर्थाः, now for no word I don't know the meaning, you can look up in the dictionary, परन्तु द्रव्यं विहाय अन्येषु अर्थेषु यदा एते शब्दाः प्रयुज्यन्ते तदा एते सर्वे निपातसंज्ञकाः भवन्ति। अतः चादिगणस्य केचन शब्दाः अनेकार्थाः सन्ति। एतादृशानां शब्दानां केवलम् अद्रव्यवाचके अर्थे एव निपातसंज्ञाविधानार्थम् असत्त्वे इति शब्दः अत्र स्थापितः अस्ति। यथा चादिगणे विद्यमानस्य पशु इति शब्दस्य द्वौ अर्थौ स्तः। जन्तुः इत्युक्ते एनिमल, प्राणी इति एकः अर्थः, नो चेत् सम्यक्, अप्रोप्रियेट्, उचितम् इति अपरः अर्थः। This is actually very interesting. I'm running out of time, but I remember in school when I gave an answer to some question, one of our teachers purposely said Pashu and wanted to say Samyak and purposely said Pashu. So it also creates a hilarious situation, also a chance to teach some new word. So that happened in my school, so I just remembered. So पशु इति शब्दस्य जन्तु इति एकः अर्थः, सम्यक् उचितम् इति अपरः अर्थः। एताभ्यां केवलं सम्यक् अस्मिन् अर्थे इत्युक्ते असत्ववाचके अर्थे एव अयं शब्दः निपातसंज्ञकः अस्ति। जन्तु इति अर्थे अयं शब्दः निपातसंज्ञकः नास्ति। अग्रिमं सूत्रं प्रादयः। सो दैट वाज अबाउट चादयो सत्वे। प्रादयः, प्र आदयः,
असत्वे इति अनुवर्तते। अतः प्रादिगणस्य शब्दाः प्र परा अपसम एते सर्वे शब्दाः प्रादिगणस्य शब्दाः असत्ववाचके अर्थे निपातसंज्ञकाः भवन्ति। प्रादिगणे अपि केचन शब्दाः सन्ति, ओन्ली 22 वर्ड्स आर देयर, परन्तु तत्रापि केचन शब्दाः सन्ति। यथा परा इति शब्दः अस्ति, श्रेष्ठा इत्यस्मिन् अर्थे अपि अयं शब्दः प्रयुज्यते। परा विद्या इत्युक्ते श्रेष्ठा विद्या, तत्र लिङ्गवाचकः शब्दः, अतः तस्मिन् अर्थे अयं शब्दः निपातसंज्ञकः नास्ति। वि इति शब्दः अस्ति, अमरकोशे वि इति शब्दस्य एकः अर्थः खगः पक्षी इति दत्तः अस्ति। अस्मिन् अर्थे अयं निपातसंज्ञकः नास्ति। अन्येषु अर्थेषु इत्युक्ते उपसर्गरूपेण प्रादिरूपेण इत्युक्ते विशेषः अस्मिन् अर्थे यदा प्रयुज्यते तदा अत्र विहरति नो चेत् विशेषः इत्येतेषु अर्थेषु अयं निपातसंज्ञकः अस्ति। अतः अत्र असत्वे इति किमर्थं, पराजयते इत्यत्र विद्यमानस्य असत्ववाचकस्य परा इति शब्दस्य निपातसंज्ञा अस्ति, परन्तु परा विद्या श्रेष्ठा विद्या इत्यत्र प्रयुक्तस्य परा इति शब्दस्य निपातसंज्ञा नास्ति। एवमेव पक्षी इत्यस्मिन् अर्थे प्रयुक्तस्य वि इति प्रातिपदिकस्य निपातसंज्ञा नास्ति। अनेन प्रकारेण अनेन प्रकारेण क्षादयः एते अपि असत्ववाचके अर्थे निपाताः, तथा च प्रादयः इति अपि असत्ववाचके अर्थे निपाताः। यदा निपातसंज्ञा तदा अव्ययसंज्ञा, अतः अव्ययसंज्ञा अपि असत्ववाचके अर्थे एव। अनलेस इट बिकम्स निपात इट कैनॉट बिकम अव्यय, इट रोल्स अप। स्वरादि निपातम अव्ययम, प्रारंभे निपातसंज्ञा तदनन्तरम अव्ययसंज्ञा। निपातसंज्ञा कस्य, चादिगणस्य शब्दानाम् असत्ववाचके अर्थे निपातसंज्ञा, प्रादिगणस्य शब्दानाम् अपि असत्ववाचके अर्थे निपातसंज्ञा। अग्रिमं सूत्रमस्ति उपसर्गाः क्रियायुगे। अत्र तु ते एव शब्दाः प्र परा अप इत्येव शब्दाः, अतः नूतनरूपेण निपातानां विधानं नास्ति, परन्तु अत्र उपसर्गसंज्ञायाः विधानं कृतमस्ति। प्रादयः क्रियायोगे उपसर्गसंज्ञाः स्युः। लोपशाकल्यस्य हैज गॉटन रीड ऑफ द यकार, दिस इज नॉट अ टाइपिंग मिस्टेक। क्रियायोगे प्लस उपसर्गसंज्ञा, क्रियायोगय उपसर्गसंज्ञा, लोपशाकल्यस्य क्रियायोग उपसर्गसंज्ञाः। सो प्रादयः क्रियायोगे उपसर्गसंज्ञाः स्युः। सर्वे प्रादयः क्रियायाः योगे यदा प्रयुज्यन्ते तदा ते उपसर्गसंज्ञकाः भवन्ति। इदानीं पश्यतु, क्रियायाः योगे इत्युक्ते क्रियया सह सम्बन्धः भवेत्। केवलं तत्र वाक्ये क्रियावाचकः शब्दः भवेत् इति अर्थः नास्ति, नो चेत् प्रत्येकं वाक्ये क्रियावाचकः शब्दः अस्ति एव। क्रियावाचकेन शब्देन इति क्रियावाचकेन शब्देन सह इति केवलम् अर्थः नास्ति, अपि तु क्रियया सह अन्वयः भवेत्। इट शुड बी सिमेंटिकली एसोसिएटेड विथ दैट वर्ब। क्रियावाचकेन शब्देन सह अन्वयः भवेत्, तदा एव तस्य उपसर्गसंज्ञा भवति। कानिचन उदाहरणानि पश्यामः। आगच्छति, आ इत्यस्य गच्छति इत्यनेन सह अन्वयः अस्ति। आगतम्, आ इत्यस्य गमनक्रियया अन्वयः अस्ति। सो इट कैन बी तिङन्तम्, इट कैन बी कृदन्तम्, दैट डजंट मैटर। प्रपरा अपसम इत्येतस्य प्रादिगणस्य शब्दस्य क्रियया सह साक्षात् अन्वयः भवेत्। आगमनम् इत्यत्र सर्वत्र आ इति उपसर्गसंज्ञकः, यतोहि अस्य गमधातुना सह अन्वयः अस्ति। उपकृष्णम, कृष्णस्य समीपम इत्यत्र उप इत्यस्य प्रादि संज्ञा अस्ति, परंतु उपसर्ग संज्ञा नास्ति। किमर्थं नास्ति, अत्र क्रिया कापि न विद्यते, देयर इज नो क्रिया एट ऑल, सो वेयर विल अन्वय कम फ्रॉम, सो क्रिया एव नास्ति। दीज टू आर सिंपल एग्जांपल्स। अ लिटिल कॉम्प्लेक्स एग्जांपल, रामः ग्रामं प्रति गच्छति, ही गोes टुवर्ड्स द विलेज। अत्र अपि प्रति इति शब्दः उपसर्गसंज्ञकः नास्ति। किमर्थं नास्ति, क्रिया तु अस्ति किल, परन्तु प्रति इति शब्दस्य अन्वयः क्रियया सह नास्ति। रामः ग्रामं प्रति गच्छति इति न वदामः, रामः ग्रामं प्रति गच्छति इति आशयः अस्ति। अतः प्रति इत्यस्य अन्वयः ग्रामपदार्थेन सह अस्ति, गमधातुना सह नास्ति। रामः ग्रामम् अभिलक्ष्य गच्छति, रामः ग्रामस्य दिशि गच्छति इति अस्य वाक्यस्य अर्थः। अतः अत्रापि प्रति इति उपसर्गसंज्ञकः नास्ति, उपकृष्णम् इत्यत्रापि उप इति उपसर्गसंज्ञकः नास्ति। प्रादिसंज्ञा तु अवश्यम् अस्ति,
किमर्थं प्रादयः इत्यनेन प्रादिगणे विद्यमानाः शब्दाः सर्वे प्रादिसंज्ञकाः एव, परन्तु क्रियायाः योगः अस्ति चेत् तदुपरि अन्या एका संज्ञा इत्युक्ते उपसर्गसंज्ञा विधीयते, सा उपसर्गसंज्ञा अत्र उपकृष्णं नो चेत् ग्रामं प्रति गच्छति इत्येतेषां सन्दर्भे न वर्तते. Now, as I mentioned in yesterday's class, there are going to be some optional self-study material. So this entire slide gives additional information about Upasargaha Kriya Yoge Sutram for those who are interested. Yet another slide for Upasargaha Kriya Yoge Sutram for those who are interested. Not in the syllabus, not in the homeworks, not in the exam. Those of you who are interested in the grammar can read, others can safely ignore. Agre gacchamaha. Idanim swaradi nipatam avyayam. So we have studied now what is nipatas. Idanim swaradi nipatam avyayam iti sutram pashyamaha. Saralameva sutram. Swaradi nipatam iti samahara dvandvaha. Swaradayah shabdaha nipatascha avyay samnikaha bhavanti. So स्वरादिगणस्य शब्दाः निपात सम्यक शब्दाः अव्यय सम्यकाः भवन्ति. निपात संज्ञा एकस्मिन् अधिकारे युक्ता अस्ति. पुनः स्मारयामि. निपात संज्ञा प्राग्दीश्वराः निपातः अस्मिन् अधिकारे युक्ता अस्ति. चादिगणस्य प्रादिगणस्य च शब्दा असत्ववाचिनी अर्थे एव निपात संज्ञकाः भवन्ति. अतः तेषु एव अर्थेषु अव्ययसंज्ञाम् अपि ते प्राप्नुवन्ति. अतः पशु इति अर्थः सम्यक् पशु इति शब्दः सम्यक् अस्मिन् अर्थे निपातसंज्ञकः, अतः तस्मिन् एव अर्थे अव्ययसंज्ञकः. परन्तु प्राणी अस्मिन् अर्थे सः निपातसंज्ञकः नास्ति, अतः तस्य अव्ययसंज्ञा अपि न सम्भवति. अव्ययप्रदेशः अव्ययसर्वनाम कच् प्राक्तेः. देयर आर वेरियस सूत्रास व्हिच यूज अव्ययसंज्ञा. बिफोर वी मूव अहेड, एकः मुख्यः विषयः अत्र किमुक्तं स्वरादि निपातम् अव्ययम्. निपातस्य संदर्भेण असत्ववाचके अर्थे इति विषयः अस्माभिः दृष्टः. स्वरादिगणस्य शब्दानां विषये असत्ववाचकत्वं नावश्यकम्. Swaradi is kept separate. Asatvavachake was only for chadis, pradis, etc. which were in the nipatas. बहिः निपातेभ्यः बहिः स्वरादिगणः यत्र स्थापितः अस्ति अत्र तस्य विषये सत्ववाचकम् असत्ववाचकं न चिन्तनीयम्. सो इफ यू गो टू दैट स्वरादिगण, तत्र स्वरादिगणे प्रथमः एव शब्दः स्वर इत्युक्ते स्वर्गः. स्वर इति शब्दस्य अर्थः, because of some problem on my screen, I cannot highlight that, but it should be visible over here. Atra kutrachit asti. Swaraha. So swaradigane vidyamana swar, not swara. Swar iti shabdaha asya arthaha asti swargaha iti. अस्मिन् अर्थे अयम् अवश्यं लिंग संख्यान्वितः इत्युक्ते द्रव्यवाचकः सत्ववाचकः अस्ति, परन्तु तथापि अस्य स्वरादिगणे विद्यमानत्वात् अव्ययसंज्ञा अवश्यं भवति. सो रिमेम्बर, असत्ववाचकत्वं केवलं निपातानां विषये एव चिन्तनीयम्. स्वरादिगणस्य शब्दाः सत्ववाचिनी अर्थे अपि अव्ययसंज्ञकाः अवश्यं सन्ति. स्वर इत्यस्य अर्थः स्वर्गः इति. अयं लिङ्गसंख्यान्वितः शब्दः, अस्मिन् अर्थे अपि अयम् अव्ययसंज्ञकः अवश्यम् अस्ति. And why are we studying all these avyayas? एतेषाम् अध्ययनं किमर्थं क्रियते? सुबन्तप्रक्रियायाः अध्ययनं प्रचलत् अस्ति. तर्हि तत्र अस्माकं सुबन्तप्रक्रियायाः प्रक्रियाविशिष्टं प्रथमं सूत्रम् अव्ययाद् आप्सुपः. अव्ययाद् विहितस्य आप प्रत्ययस्य इत्युक्ते टाब्डाप् चाप् प्रत्ययस्य तथा च सुप् प्रत्ययस्य लुक् भवति. We will keep aap aside. We will not talk about it because this is not discussion of the three pratyas, but sup is the only thing that we will focus on. So avyayat vihitasya ityukte avyaya samyakat vihitasya sup pratyasya luk bhavati. Yatra kutrapi avyaya samyakah shabdah तत्र तस्मात् विहितः सु औजस् कश्कोपि प्रत्ययः स्यात् तस्य लोपः इत्युक्ते लुक् भवति. च प्लस सु, च प्लस औ, च प्लस ज, जस् इत्यादि सर्वं च इत्येव तिष्ठति. सु प्रत्ययस्य औ जस् इत्येतेषां प्रत्ययानाम् अनेन सूत्रेण लुक् भवति. अतः सुलभतमा प्रक्रिया अव्ययानाम्. सर्वेषाम् अव्ययानां सुप्रत्ययं तत्र संस्थापितस्य लोपः क्रियते चेत् अन्तिमम् उत्तरं लभ्यते.
अनेन प्रकारेण प्रक्रियायाः प्रथमं सूत्रं यः सुप् प्रत्ययस्य सर्वत्र लुक् करणीयः अव्ययादाप्सुपः इति सूत्रम्. Let me take a small pause. If there are questions, I can answer. Otherwise, at least 30 more minutes I have to talk. Agre gacchamaha. So we have discussed about various. So basically, till this point, एतावत् पर्यन्तं प्रातिपदिकानां लिङ्गस्य आधारेणैव चिन्तनं क्रियमाणम् आसीत्. पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग तत्र स्त्रीलिङ्गस्य प्रकाराः तत्र भाषितपुंस्कं तदनन्तरं लिङ्गमेव नास्ति अविशिष्टलिङ्गं तथा च अव्ययम् इति सर्वम् अध्ययनम् अस्माभिः यत् कृतम् अद्यतने पाठे एतावत् पर्यन्तं यत्किमपि अध्ययनम् अस्माभिः कृतं तत्सर्वं लिङ्गस्य सन्दर्भेण आसीत्. इदानीं लिङ्गम् इति विषयं त्यक्त्वा अग्रे गच्छामः. सो वी हैव ओनली कवर्ड वन आस्पेक्ट ऑफ द क्लास लिङ्ग इत्यस्य आधारेण अध्ययनम्. इदानीम् अग्रे गच्छामः. कानिच प्रातिपदिकानाम् अन्येन अपि प्रकारेण वर्गीकरणं क्रियते. सुबन्तप्रक्रियासु एतादृशं वर्गीकरणम् अपि बहु महत्त्वपूर्णम् अस्ति. तत्र प्रथमः विषयः धातुसंज्ञकानि प्रातिपदिकानि. some pratyayas some pratipadicas have krut pratyaya. Let me speak in Sanskrit. So tatra kechana krut pratyayaha ye dhatubhyah vidhiyante te sarvapaharinah santi. इत्युक्ते धातु प्लस कृत प्रत्ययः इति यत्र प्रयोगः क्रियते तत्र कृत प्रत्ययस्य सम्पूर्णरूपेण लोपः भवति. केचन कृत प्रत्ययाः तादृशाः सन्ति. धातोः कृत् प्रत्ययस्य योजनं क्रियते चेत् प्रातिपदिकस्य निर्माणं भवति. यथा पठ प्लस अनीय बिकम्स पठनीय प्रातिपदिकम् अस्ति. परन्तु केचन कृत् प्रत्ययाः एतादृशाः सन्ति तेषां सम्पूर्णरूपेण लोपः भवति. एतादृशे लोपे कृते किमपि न अवशिष्यते. अतः एते सर्वापहारिणः. सर्व अपहारी टेक अवे एवरीथिंग. आई मीन एवरीथिंग फ्रॉम द प्रत्यय गोज अवे. एते सर्वापहारिणः प्रत्ययाः. एते प्रत्ययाः यदा धातुभ्यः विधीयन्ते तदा तत्र सर्वे प्रत्ययस्य सर्वेषां वर्णानां लोपे कृते किमपि न अवशिष्यते. क्विप् इति कश्चन प्रत्ययः अस्ति, क्विन् अस्ति, विच् अस्ति, विट् अस्ति, ण्वि अस्ति. केचन एतादृशाः प्रत्ययाः सन्ति. इदानीम् एतेषां प्रक्रिया इदानीम् अस्माभिः नावश्यकी. केवलम् एतादृशाः प्रत्ययाः सन्ति इत्येव अस्माभिः अवगन्तव्यम्. किमर्थमिति चेत् एतादृशाः प्रत्ययाः यदा धातुभ्यः विधीयन्ते तदा तस्य प्रत्ययस्य सम्पूर्णरूपेण लोपे जाते धातुः स्वयमेव प्रातिपदिकरूपेण कार्यं करोति. द धातु इट्सेल्फ acts as a प्रातिपदिक. एतानि प्रातिपदिकानि धातु सम्यकानि प्रातिपदिकानि नाम्ना ज्ञायन्ते. अतः प्रातिपदिकानाम् एकः विशिष्टः गणः अस्ति धातु सम्यकानि प्रातिपदिकानि. इत्युक्ते मूलरूपेण धातुः तत्र कृत् प्रत्ययः स्थापितः परन्तु सः कृत् प्रत्ययः सम्पूर्णरूपेण विनश्यति. केवलं धातुः अवशिष्यते. कृत् तद्धित समासाश्च इति प्रातिपदिकसंज्ञा भवति. अतः इदं धातु सम्यकं प्रातिपदिकम्. अस्मिन् सन्दर्भे एका विशिष्टा उक्ति अपि अस्ति. उक्ति अ सेयिङ्ग्. क्विबन्ताः. क्विबन्ताः इत्युक्ते क्विप् प्रत्ययान्ताः. बट क्विबन्ताः इज जस्ट अ रिप्रेजेंटेशन. क्विनन्ताः विजन्ताः विटन्ताः सर्वमपि वक्तुं शक्यते. क्विबन्ताः धातुत्वं न जहति प्रातिपदिकत्वम् अपि न मुञ्चन्ति. क्विबन्ता words do not leave their dhatu property and do not leave their pratipadika property. So very unique case धातु सम्यकानि प्रातिपदिकानि. क्विबन्तानि क्विन्नन्तानि विजन्तानि all these यत्र यत्र प्रत्ययस्य सम्पूर्णरूपेण लोपः भवति तत्र तत्र मूलः धातुः एव प्रातिपदिकरूपेण कार्यं करोति. सः धातुत्वम् अपि न त्यजति. सः प्रातिपदिकत्वं स्वीकरोति. एतानि धातुसंज्ञकानि प्रातिपदिकानि. सो द्वेष्टि द वन हु हेट्स द्विष इति धातुः तत्र क्विप् प्रत्यये कृते क्विप् प्रत्ययस्य लोपः द्विष इत्येव प्रातिपदिकं सिद्ध्यति. इट इज देयर आई थिंक इन आवर धातु इन आवर शब्द पाठ द्विट द्विषौ द्विषः इति रूपाणि भवन्ति. वी कैन सी इन द शब्द पाठ.
द्विष इति प्रातिपदिकम् अस्ति, शकारान्तपुल्लिङ्गः शत्रुः इति तस्य अर्थः। सो द्विष इति धातोः क्विप् प्रत्यये कृते द्विष इत्येव प्रातिपदिकं सिद्ध्यति। युज इति धातोः क्विन् प्रत्यये कृते युज इत्येव प्रातिपदिकं सिद्ध्यति। सुगण, सो तत्र उपसर्गसहितः धातुः अस्ति, उपसर्गसहितः धातुः तत्र विच् इति प्रत्यये कृते सुगण, वी हैव सीन दिस प्रातिपदिकम इन द संधि प्रकरणम, सुगण षष्ठा गुणो कुक्तुक्षरी एंड सो ऑन। तो सुगण इति अपि प्रातिपदिकम, परंतु इदं धातु सम्यकम इति नोच्यते, धात्वन्तम इति उच्यते। किमर्थम् इति चेत् सुगण इत्यत्र केवलं गण इति धातुः अस्ति, सु इति धातुः नास्ति, अतः सुगण इति धात्वन्तः शब्दः, धातु सम्यकः नास्ति, धात्वन्तः शब्दः। अतएव अत्र विच् प्रत्यये कृते सुगण इति धात्वन्तं प्रातिपदिकम्। एवमेव ग्रामणी अस्माभिः इदानीमेव दृष्टं, धात्वन्तं प्रातिपदिकं, ग्राम प्लस नी प्लस क्विप, क्विप प्रत्ययस्य लोपे कृते ग्रामणी, किंचित् परिवर्तनं भवति नकारस्य नकारः इत्यादिकं, परन्तु तद् इदानीम् अप्रस्तुतं, प्रत्ययस्य लोपः भवति इति विशेषः। अतः ग्रामणी इति धात्वन्तं प्रातिपदिकं। विश्वं पाति इत्युक्ते विश्वं रक्षति, पूर्वस्मिन् वर्गे गो गावं रक्षति, गाः रक्षति इति अपि अस्माभिः दृष्टं। सो तत्र गोपाः विश्वपाः, अत्रापि विश्वपा गोपा इति धात्वन्तं प्रातिपदिकम्। अतः अत्र एकः मुख्यः वर्गः धात्वन्त प्रातिपदिकानि इति भिन्नेषु सूत्रेषु, उगिदचां सर्वनाम नॉट उगिदचां विशेष भिन्नेषु सूत्रेषु धात्वन्त प्रातिपदिकानां संदर्भेण विशिष्टानि कार्याणि उक्तानि वर्तन्ते। अचिष्णु धातु भ्रुवांग भो यंग वंगो इत्यादिषु सूत्रेषु धातु इति शब्दः अस्ति, तत्र धातु सम्यकं प्रातिपदिकम् इति तस्य अर्थः, तत्र भिन्नानि कार्याणि उक्तानि वर्तन्ते। So this is a background. We will actually see the karyas starting the next class. So iti dhatu samyakani pratipadikani. अग्रे अस्ति उगित् प्रातिपदिकानि। उगित् इत्युक्ते उक् प्रत्याहारस्य वर्णः इत् सम्यकः यत्र विद्यते। उक् प्रत्याहार इत्युक्ते उ ह्रस्व उकारः दीर्घ उकारः, नो चेत् ऋकारः, नो चेत् ह्रस्व ऋकारः, नो चेत् दीर्घ ऋकारः, तथा च लुकारः। तत्र एतेभ्यः कश्चन शब्दः इत्सम् वर्णः, एतेभ्यः कश्चन वर्णः इत्सम्यकरूपेण यत्र विद्यते तत् प्रातिपदिकम् उगित् प्रातिपदिकम्। इदानीं पश्यन्तु, प्रातिपदिकं द्विप्रकारकम् अस्ति, सॉरी उगित् प्रातिपदिकं द्विप्रकारकम् अस्ति। कश्चन धातुः अस्ति, सः तदनन्तरं तस्मात् धातोः कश्चन प्रत्ययः प्रयुज्यते, धातुः नो चेत् प्रातिपदिकं। लेट्स् टेक् स्लोली वन बाय वन। सो कश्चन धातुः अस्ति, तस्मात् कश्चन प्रत्ययः प्रयुज्यते चेत् कृत् प्रत्ययः प्रयुज्यते, नो चेत् उणादि प्रत्ययः प्रयुज्यते चेत् प्रातिपदिकं सिद्ध्यति। सो धातु प्लस कृत् प्रत्ययः और उणादि प्रत्ययः इति प्रातिपदिकम्। इदं प्रातिपदिकम् उगित् अस्ति इत्यस्य कः अर्थः इति चेत् धातुः मूलरूपेण उगित् अस्ति, अतः तस्य उगित् गुणधर्मः प्रातिपदिके अपि आगच्छति। नो चेत् प्रत्ययः उगित् अस्ति, अतः तस्य उगित् गुणधर्मः प्रातिपदिके आगच्छति। It is as if saying that I am cooking, say, a vegetable, and the vegetable is, say, salty because one of the component had an extra salt which came up in the final product. Exactly in the same way, प्रातिपदिकम उगित अस्ति इत्यस्य कः अर्थः इति चेत् धातुः मूलरूपेण उगित अस्ति, तस्य उगित्वं प्रातिपदिके अपि आगच्छति। नो चेत् कृत् प्रत्ययः, नो चेत् उणादि प्रत्ययः उगित् अस्ति, तस्य उगित्वत्वं प्रातिपदिके आगच्छति। अनेनैव प्रकारेण प्रातिपदिकात् तद्धित प्रत्यये कृते यद् नूतनं प्रातिपदिकं सिद्ध्यति, तत्रापि एतादृशम् अस्माभिः विवरणं कर्तुं शक्यते। अतः उगित् प्रातिपदिकम् इत्युक्ते प्रातिपदिके साक्षात् उक् प्रत्याहारस्य वर्णः नास्ति। You do not find pratipadicas which have any itsamyaka letter, because प्रातिपदिकानाम् उपदेशः न क्रियते। इत्सम्यकवर्णाः केवलम् उपदेशे सन्ति। प्रातिपदिकानाम् उपदेशः, उपदेशः इत्युक्ते आवली, धातूनाम् आवली अस्ति, गणपाठस्य आवली अस्ति, परन्तु प्रातिपदिकानां विशेषरूपेण आवली न वर्तते। अतः प्रातिपदिकेषु साक्षात् इत्सम्यकवर्णाः न सन्ति,
परन्तु तत्र प्रातिपदिकेषु इत्सम्यकवर्णाः कथं परिगण्यन्ते इति चेत् धातुः नो चेत् प्रातिपदिकं तस्मात् उगित् प्रत्ययः योज्यते चेत् यत् प्रातिपदिकं सिद्ध्यति तद् उगित् अस्ति इति स्वीक्रियते। उदाहरणं शत्रु इति उगित् प्रत्ययः, क्तवतु इति उगित् प्रत्ययः, कुवसु इति उगित् प्रत्ययः। सो इफ यू अप्लाई शत्रु टू पठ, पठत् इति यद् शत्रु प्रत्ययान्तं प्रातिपदिकं सिद्ध्यति तत्र यद्यपि दृश्यरूपेण इत्सम्यकः उकारः न वर्तते तथापि पठत् इति उगित् प्रातिपदिकम् एव स्वीक्रियते। किमर्थम् उगित् प्रातिपदिकम्? उगित् प्रत्ययस्य योजनेन तस्य निर्माणं जातम्। एवमेव क्तवतु इति प्रत्ययः अस्ति। गम प्लस क्तवतु इत्यत्र गतवत् इति प्रातिपदिकम् उगित् प्रातिपदिकम् अस्ति। कुवसु इति प्रत्ययः अस्ति। सेदिवस् इति कुवसु प्रत्ययस्य योजनेन निर्मितं प्रातिपदिकम् उगित् प्रातिपदिकम् अस्ति। विद्वस् इति प्रातिपदिकम् अपि शत्रु प्रत्ययस्य योजनेन एव सिद्ध्यति। विद ज्ञाने वेत्ति इति अदादिगणस्य धातु अस्ति। अस्मात् धातोः शत्रु प्रत्यये कृते विद्वस्, स्पेशल प्रक्रिया गोज ओवर हियर, विद्वस् इति शब्दः सिद्ध्यति। अतः विद्वस् इति अपि उगित् प्रातिपदिकम् एव अस्ति। अतः उगित् कृत् प्रत्ययस्य आधारेण निर्मितं प्रातिपदिकम् उगित् प्रातिपदिकम् अस्ति। So even if you do not see that ukara in those pratipadicas, it is still ugit pratipadika. Similarly, ugit tadhita pratyayah api asti. Matup iti pratyayah, vatup, iyasun, matup इत्यत्र सर्वत्र इत्सम्यकः उकारः अस्ति। अतः अयम् उगित्, एते सर्वे उगित् प्रत्ययाः। एतेषां योजनेन निर्मितानि प्रातिपदिकानि अपि उगित् प्रातिपदिकानि एव। यथा बुद्धिमत् इति अस्ति, मतुप् प्रत्ययस्य योजनेन सिद्धम्। यावत् इति अस्ति, वतुप् प्रत्ययस्य योजनेन सिद्धम्। वी हैव सीन दिस व्हाइल टॉकिंग अबाउट बहुगण वतुडति संख्या, सो दैट इज द वतुप् प्रत्यय। गरीयस् इति अस्ति, इयसुन् प्रत्ययस्य योजनेन सिद्धम्। कुमुद्वत् इति अस्ति, डमतुप् प्रत्ययस्य योजनेन सिद्धम्। एतानि सर्वाणि अपि उगित् प्रातिपदिकानि सन्ति। किमर्थं? तत्र उगित् तद्धित प्रत्ययः अस्ति। उणादि प्रत्ययः अपि उगित् भवितुमर्हति, तस्य योजनेन सिद्धानि प्रातिपदिकानि अपि उगित् प्रातिपदिकानि। यथा डुम्सुन् इति कश्चन उणादि उगित् प्रत्ययः अस्ति। डवतु इति कश्चन उणादि उगित् प्रत्ययः अस्ति। अस्य एतयोः प्रत्ययोः प्रयोगेण यानि प्रातिपदिकानि सिद्ध्यन्ति, यथा पुंस, भवत्, भवान् भवन्तौ भवन्तः, दैट्स द भवत्, भवान् कुत्र अस्ति एंड सो ऑन। सो दीज आर अगेन उगित् प्रातिपदिकास्। एते मूलरूपेण अव्युत्पन्न प्रातिपदिके। किमर्थमिति चेत् उणादि प्रत्ययस्य योजनेन सिद्धे, उणादीनि अव्युत्पन्नानि प्रातिपदिकानि। तथापि सुबन्त प्रक्रियायां मूलम् उणादि प्रत्ययं दृष्ट्वा एतेषाम् उगित्त्वम् अवश्यमेव स्वीकर्तव्यम्। अनेन प्रकारेण मुख्यरूपेण उगित् प्रत्ययः यत्र धातोः प्रातिपदिकात् वा विधीयते तत्र उगित् प्रातिपदिकं सिद्ध्यति। अस्य उगित् प्रातिपदिकस्य इत्युक्ते उगित् प्रत्ययस्य आधारेण, इत्युक्ते धातुः प्लस प्रातिपदिक, धातुः और प्रातिपदिकम प्लस उगित् प्रत्ययः इति उगित् प्रत्ययस्य आधारेण सिद्धाः ये उगित् शब्दाः, यानि उगित् प्रातिपदिकानि, तेषां विषये विशिष्टं कार्यं भवति। किं कार्यं? सूत्रं तु अग्रिमे वर्गे पाठयामि, परन्तु इदानीं केवलं संक्षेपेण वदामि। सर्वनामस्थाने परे नुमागमः भवति। Now you see, I am using a full technical sentence and you are able to understand. This is the power of learning in sequence. So sarvanamasthane pare numagamah bhavati. See, take the pratipadikam bhavat. This is an ugit pratipadikam. तत्र सर्वनामस्थान सम्यकः औ प्रत्ययः पुल्लिंगे प्रयुज्यते चेत् नुमागमे कृते भवन्तौ इति रूपं सिद्ध्यति। नो अदर प्रक्रिया, जस्ट द नुमागम। टेक गतवत्, what is औ प्रत्ययान्त रूपम? गतवन्तौ। टेक विद्वस्, vidvansau. So akara comes, but nakara also comes over there. Yavantau, buddhimantau, gariyansau.
and compare and contrast it with a random word called marut. Marut, marutau, marutaha. No numagama. So उगित प्रातिपदिकानां कः विशेषः सर्वनामस्थाने परे उगित प्रातिपदिकानां नुमागमः भवति उगितचां सर्वनामस्थाने धातोः इति सूत्रम. You see it at the right point in time. I just wanted to show you the power why I am building all this background. There is a reason why I spent time in yesterday's class to explain what Sarvanamasthana is. There is a reason why I'm spending time in today's class to explain what Ugit Pratipadikas is. Everything is going to get connected together starting the next class. So, etat Ugit Pratipadikānām viषये. I still need at least 20 minutes, so please bear with me because there's some more material to cover. Simple material actually. अग्रे महाविषयः अस्ति नकारान्तप्रातिपदिकानि. वेरी सिंपल. नकारान्तप्रातिपदिकानि इत्युक्ते तानि प्रातिपदिकानि येषाम् अन्ते नकारः विद्यते. राजन्, नामन् इति उदाहरणम्. प्रक्रियासौलभ्यार्थम् एतानि प्रातिपदिकानि त्रिषु गणेषु विभाजितानि सन्ति. Purely for simplifying the prakriya, subanta prakriya, which we will see starting next class. प्रक्रिया सौलभ्यार्थम नकारांत प्रातिपदिकानि त्रिषु गणेषु विभाजितानि सन्ति. इन्नन्त प्रातिपदिकानि तानि प्रातिपदिकानि येषाम् अन्ते इन् इति विद्यते. शशिन, दण्डिन, करिन, मन्त्रिन. सो इन्नन्त प्रातिपदिकानि. सेकेंड ग्रुप इज अन्नंत प्रातिपदिकानि येषाम् अन्ते अन्न इति विद्यते. सो मूर्धन, नामन, दशन, आत्मन, राजन. सो अन्नंत प्रातिपदिकानि. And then the third category is तानि प्रातिपदिकानि येषु कश्चन हल वर्णः अस्ति. तस्माद् हल वर्णात् अनन्तरं वन इति अस्ति, नो चेत् मन इति अस्ति. So you have a vyanjana and then there is one or there is a mana. वन इति अस्ति, नो चेत् मन इति अस्ति. So यज्वन् इत्यत्र हल वर्णात् अनन्तरं वन इति अस्ति. आत्मन् हल वर्णात् अनन्तरं मन इति अस्ति. एतानि सर्वाणि येषाम् अन्ते हल वर्णात् अनन्तरं वन अथवा मन इति विद्यते तानि वन्नन्त संयोग प्रातिपदिकानि. संयोगः अस्ति तदनन्तरं च वन अस्ति. अतः वन्नन्त संयोग नो चेत् मन्नन्त संयोग प्रातिपदिकानि. And obviously etani annantani api santi, because annanta is only one small counterpart. It is like if a number is divisible by 10, it is always divisible by 5 because it is a smaller subset. Exactly in the same way etani annantani api avashyam santi, parantu tadupari etani vannantani no chet mannantani api santi. Tatra purvam sanyogah bhavet iti avashyakam. You just cannot have one, say I don't know, say a one, something like that. You cannot just have a one. It should have a hal letter over there. So yesham ante hal varnādanantaram one अथवा हल वर्णादनन्तरं मन इति विद्यते तानि वन्नन्त मन्नन्त संयोग प्रातिपदिकानि. अनेन प्रकारेण नकारान्त प्रातिपदिकानि त्रिषु गणेषु विभाजितानि. अत्रापि कारणं वर्तते. किं कारणं वर्तते पश्यामः. इफ a word belongs to this middle set and not to this third set, इत्युक्ते अन्नन्तम् अस्ति परन्तु वन्नन्तं नास्ति, मन्नन्तं नास्ति. एकम् उदाहरणं राजन् इति अस्ति. अन्नन्तम् अस्ति परन्तु वन्नन्तं नास्ति, मन्नन्तं नास्ति. नामन् इति अस्ति. अन्नन्तम् अस्ति परन्तु वन्नन्तं मन्नन्तं नास्ति. इवन दो देयर इज अ मन ओवर हियर, हल वर्णः आवश्यकः. हल वर्णात् अनन्तरं मन इति अस्ति चेदेव वन्नन्त मन्नन्त. सो राजन्, नामन् इति अन्नन्तम् अस्ति परन्तु वन्नन्तं नास्ति. ये शब्दाः अन्नन्ताः परन्तु वन्नन्ताः मन्नन्ताः संयोगपूर्वाः न, तेषु तस्य नकारात् पूर्वं विद्यमानस्य अकारस्य सुबन्त प्रक्रियायां लोपः भवति. सो वी से नाम्नः, नाम्ना, नाम्नी, नाम्ने अकारस्य लोपः भवति. एवमेव राजन्, राज्ञः, राज्ञी, राज्ञे अकारस्य लोपः भवति. परंतु आत्मन इत्यस्य विषये आत्मनः, आत्मनि, आत्मने लोपः न भवति. अनेन प्रकारेण सो वेरी ब्यूटिफुल क्लासिफिकेशन हैज बीन डन. स्पेसिफिक ओवरलैप
indicates a specific set of sutras. So atra innant pratipadikaas, annant pratipadikaas, तथा च वन्नंत मन्नंत संयोग प्रातिपदिकास इति त्रिप्रकारकम वर्गीकरणम अत्र क्रियते. I have finished 85 or 90% of the class. Two more important concepts are remaining. I will continue. Feel free to disconnect if you have other commitments. एतावत् पर्यन्तं मया प्रातिपदिकानां विषये चिन्तनं कृतम्. इत्युक्ते लिङ्गस्य आधारेण, तदनन्तरं धातुसंज्ञकानि प्रातिपदिकानि, उगित् प्रातिपदिकानि, नकारान्त प्रातिपदिकानि इति सर्वं चिन्तनम् अस्माभिः कृतम्. इदानीं किञ्चित् अग्रे गच्छामः. तस्मात् प्रातिपदिकात् यदा प्रत्ययः विधीयते, when the sup pratyaya is attached to that pratipadikam, in presence of the sup pratyaya, pratipadika gets a vishishta samnya. प्रत्ययस्य उपस्थितौ प्रातिपदिकस्य विशिष्टा संज्ञा भवति. तत्र तादृशं संज्ञाद्वयम् अस्माभिः अध्येतव्यम्. फर्स्ट इज something called as bha samnya. So there is a one second. There is a samnya called bha samnya, and there is another samnya called pada samnya. Not to be confused with suptingantam padam. I am coming to that for in a minute. Parantu tatra प्रातिपदिकात् प्रत्ययः यदा विधीयते तदा तस्य प्रातिपदिकस्य भ इति संज्ञा भवति, नो चेत् पदम इति संज्ञा भवति, नो चेत् किमपि न भवति. सो थ्री केसेस. किमपि संज्ञा न भवति, भ इति संज्ञा भवति, नो चेत् पदम इति संज्ञा भवति. क्रमेण पश्यामः. यस्मात् शब्दात् ज्ञाप् प्रातिपदिकात् अस्मिन् अधिकारे पाठितः प्रत्ययः. सो भ संज्ञा and pada samnya are not only related to sup pratyayas. What I told, pay close attention. Pratipadikat pratyayah vidhiyate. How many pratyayas? Many pratyayas. You can have sup pratyaya, you can have stri pratyaya, you can have tadhita pratyaya. प्रातिपदिकात् यदा प्रत्ययः विधीयते, कोऽपि प्रत्ययः स्यात्, प्रातिपदिकात् यदा प्रत्ययः विधीयते तदा प्रातिपदिकस्य भ संज्ञा भवितुमर्हति, पद संज्ञा भवितुमर्हति, नो चेत् अन्या कापि संज्ञा न भवति. अतः अत्र यस्मात् शब्दात् ज्ञाप् प्रातिपदिकात् अस्मिन् अधिकारे पाठितः इत्युक्ते एंटायर चैप्टर 4 एंड चैप्टर 5 तत्र पाठितः सुप संज्ञकः, स्त्री संज्ञकः, नो चेत् तद्धित संज्ञकः कोऽपि सर्वनाम स्थान भिन्नः. सर्वनाम स्थान प्रत्ययः अत्र न चिन्त्यते. सो सु औ जस् अम् औट् इति पुल्लिङ्गानां विषये न चिन्त्यते. तथा च शी इत्युक्ते जस् शस् नपुंसकलिङ्गानां विषये न चिन्त्यते. सु औ जस् इति पुल्लिङ्ग स्त्रीलिङ्गयोः विषये, तथा च जस् तथा शस् इत्युक्ते शी इति नपुंसकलिङ्गस्य विषये न चिन्त्यते. So sarvanama sthana bhinna. So you get rid of the sarvanama sthana. Either 5 pratyayas or 2 pratyayas. So you get rid of them. So understand, you have the whole set sarve sup pratyayaha plus sarve stri pratyayaha plus sarve tadhita pratyayaha. Ayam samuhaha asti. इदानीम् अस्मात् समूहात् सर्वनाम स्थान सम्यकाः प्रत्ययाः निष्कास्यन्ते. इत्युक्ते पुल्लिङ्गं स्त्रीलिङ्गम् अस्ति चेत् पञ्च प्रत्ययाः निष्कास्यन्ते, नपुंसकलिङ्गम् अस्ति चेत् प्रत्ययद्वयमेव निष्कास्यते. अवशिष्टाः ये प्रत्ययाः तेषु अजादि प्रत्ययः अथवा यकारादि प्रत्ययः यदि अस्ति तर्हि प्रातिपदिकस्य भ इति संज्ञा भवति. It's a useless letter that Panini Maharishi has used. No meaning about, no special significance. Just bha means what? Tad pratipadikam yasmat sarvanama sthana bhinnaha ajadi pratyayah no ched yakaradi pratyayah sthapitah asti. And always remember this, I will never repeat it again. प्रत्ययस्य आदौ इत्संज्ञा लोपः करणीयः, तदनन्तरं यथोचितम् आगमः आदेशः इति सर्वं करणीयं, तदनन्तरम् आदिवर्णः कः इति द्रष्टव्यं. पूर्वमपि मया उक्तमस्ति. अतः जस् इति प्रत्ययः स्वीक्रियते. जस् इज अ बैड एग्जांपल, बट लेट्स टेक ञे.
ञे इति प्रत्ययः यदि स्वीक्रियते तर्हि अयं हलादिः नास्ति, अत्र ङकारः इत्सम्यकः, तस्य लोपः क्रियते, लोपे कृते ए इति अवशिष्यते, अयम् अजादिः एव। अतः अस्मिन् प्रत्यये परे प्रातिपदिकस्य भ संज्ञा भवति। कानिचन उदाहरणानि पश्यामः। राजन् इति शब्दः, शस इति प्रत्ययः, सो सु औ जस् अम् औट् एतानि एते सर्वनामसंज्ञकप्रत्ययाः निष्कासिताः। शस् इति सर्वनामस्थानसंज्ञकः नास्ति, सो सर्वनामस्थानसंज्ञकः प्रत्ययः निष्कासितः अधिस्थापञ्च, शस् इति सर्वनामस्थानसंज्ञकः प्रत्ययः नास्ति, अत्र राजन् इति शब्दस्य भ संज्ञा भवति। किमर्थं? शस् इत्यत्र शकारः इत्संज्ञकः, तस्य लोपः भवति, अस् इति अवशिष्यते, अकारादि इत्युक्ते अजादि प्रत्ययः सर्वनामस्थान भिन्नः, अतः राजन् इति शब्दस्य अत्र भ संज्ञा भवति। भ संज्ञा is for the prakriti. In today's class we are only focusing on the pratipadikas, not on the pratyayas. So whatever we have discussed so far is the pratipadikas. Bha samya iti api pratipadikanan sandarbhena eva prakrutehe ityukte pratipadikasya rajan iti udaharanam, atra rajan shabdasya bha samya bhavati, परंतु राजन प्लस जस इत्यत्र भ संज्ञा न भवति। किमर्थमिति चेत् जस इति सर्वनाम स्थान संज्ञकः, पुल्लिंगे जस् प्रत्ययस्य सर्वनाम स्थान संज्ञा भवति, अतः सः निष्कासितः, अतः तत्र सः अजादिः उत यकारादि इति चिन्तनं नावश्यकं, सर्वनाम स्थान संज्ञकः अस्ति, अतः अत्र राजन् शब्दस्य भ संज्ञा न भवति। स्त्रीलिंग स्त्री प्रत्ययस्य उदाहरणं पश्यामः। देव प्लस नीप, नीप इत्यत्र ईकारः अवशिष्यते, अजादि प्रत्ययः, अतः देव शब्दस्य भ संज्ञा भवति। तद्धित प्रत्ययस्य उदाहरणं वदामि। मधु प्लस यय, अत्र य इति अवशिष्यते, यकारादि प्रत्ययः अस्ति, अतः मधु इति प्रातिपदिकस्य मधु इति शब्दस्य भ संज्ञा भवति। नपुंसकलिंगे धातृ इति यः शब्दः, तत्र औट् इति तस्य प्रत्ययः, तस्मात् प्रत्ययः, अत्र प्रथमा अत्र द्वितीया द्विवचनस्य प्रत्ययः, परन्तु नपुंसकलिङ्गम् अस्ति, अतः अत्र सर्वनामस्थान संज्ञा नास्ति, अतः अत्र धातृ शब्दस्य भ संज्ञा भवति। परन्तु धातृ पुल्लिङ्गे यदि स्वीक्रियते तर्हि औट् प्रत्यये कृते धातृ शब्दस्य भ संज्ञा न भवति। So understand what is bha samya. अष्टाध्याय्यां 6.4.29 इत्यत्र कश्चन महान् भस्य इति अधिकारः अस्ति। भस्य इत्यस्मिन् अधिकारे विद्यमानानि कार्याणि भ सम्यकस्य संदर्भेण भवन्ति। सो इदम् अधिकारसूत्रं स्टार्टिंग फ्रॉम 6.4.129 ऑल द वे अप टू एंड ऑफ 6.4 आषष्ठाध्याय परिसमाप्तेः यत्किमपि उच्यते तत् भ सम्यकस्य भवति। So this is the entire set of sutras specifically doing an action on the bha samyaka entity. So here is an example. 6 immediate next sutram padah pat इति सूत्रेण किमुच्यते? भ सम्यकस्य पाद इति शब्दस्य पद इति आदेशः भवति। सो इफ देयर इज अ भ सम्यक पाद वर्ड मीन्स व्हाट? सुपाद प्लस टा, टा प्रत्यय अस्ति, टा इत्युक्ते आ, अत्र अजादि प्रत्ययः, अतः सुपाद इत्यत्र पाद शब्दः तदनन्तरम् आ प्रत्ययः तदन्त विधिः अस्ति, अत्र पाद शब्दस्य पद आदेशे कृते सुपदा इति अन्तिमं रूपं सिद्ध्यति। So I am not teaching Padapata right now. I am just giving an example. Bhasya ityasmin adhikare vidyamanaनि sutrani tatra bha vishishtani karyani jnapayanti. Now there is a question over here. Because the pratyaya is the same for all pullinga and strilinga shabdas, for shas all letter every word will be bha. So for shas all letter every word will be bha. I don't understand what is all letter. शस् इति प्रत्ययस्य संदर्भेण सर्वनाम स्थान संज्ञा कदापि नास्ति, अतः शस् इति प्रत्ययस्य संदर्भेण तु अवश्यं तत्र भ संज्ञा भवति एव। नपुंसकलिंगे न भवति, परन्तु पुल्लिंगे स्त्रीलिंगे तु अवश्यं भवति। So that is the bha samya. The counterpart is pada samya. Very simple. Yasmat shabdat ज्ञाप प्रातिपदिकात् अस्मिन् अधिकारे पाठितः सर्वनाम स्थान भिन्नः प्रत्ययः विहितः अस्ति. So सर्वनाम स्थान you have to anyway take it out.
In that set, what we saw, अजादि प्रत्ययः अस्ति तथा च यकारादि प्रत्ययः अस्ति चेत् भ इति संज्ञा प्रकृतेः दीयते. द्वितीया संज्ञा अस्ति पदसंज्ञा. पदसंज्ञायाः कः अर्थः? शब्दस्य भ संज्ञा न भवति चेत् पदसंज्ञा विधीयते. सो इट्स अ कॉम्प्लिमेंटरी डेफिनेशन. इत्युक्ते यकारं विहाय अन्यः कोऽपि हल् वर्णः प्रत्ययस्य प्रारम्भे अस्ति. बिकॉज ऑल अजंतास आर गॉन, ऑल अजादि प्रत्ययस आर गॉन. हलादि प्रत्ययेषु यकारस्य अपि तत्र भ संज्ञायाः संदर्भेण चिन्तनं कृतम्. अतः यकारं विहाय अन्यः कोऽपि हल् वर्णः प्रत्ययस्य प्रारम्भे अस्ति चेत् प्रकृतेः पदसंज्ञा विधीयते. So we have Rajan plus Bhyam. Now you see there is going to be an enlightenment. Everything will fall right in place. Rajan plus Bhyam इत्यत्र Rajan iti शब्दात् भकारादि प्रत्ययः विहितः अस्ति. This is not a सर्वनाम स्थान. This is not ajadi. This is not yakaradi. अतः अत्र भ संज्ञा न भवति, अपितु राजन इति शब्दस्य पदसंज्ञा भवति. पदसंज्ञायां सत्यां तत् प्रातिपदिकम् अपि अस्ति. प्रातिपदिकस्य अन्ते विद्यमानस्य नकारस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपे कृते राजभ्याम् इति रूपं सिद्ध्यति. So now using the knowledge of your Sandhi Sutras, you will be able to derive lots of forms for the Rajan word. Or say for example, Atman word. Atman plus Bhyam. Atman ityatra Atman. Atman ityasya pada samnya bhavati. न लोप प्रातिपदिकान्ते से इत्यनेन नकारस्य लोपे कृते आत्मभ्याम. This is the beauty of learning everything in sequence. So अत्र पदसंज्ञायां सत्यां न लोपः प्रातिपदिकान्ते से इत्यनेन नकारलोपे कृते राजभ्याम इति सिद्ध्यति. Now one point to remember, and sometimes students get confused. If you take the full word rajabhyam, तस्य अपि पदसंज्ञा अस्ति, परंतु तत्र सुबन्तत्वात् पदसंज्ञा अस्ति. So the pada word is overloaded. सुप् तिङन्तं पदम् इत्यनेन सुबन्तस्य पदसंज्ञा अस्ति, तिङन्तस्य अपि अस्ति. अतः अत्र राजभ्याम इत्यत्र राजभ्याम इति संपूर्णस्य शब्दस्य पदसंज्ञा अवश्यम् अस्ति. But that is completely irrelevant. It is the पदसंज्ञा of the word. We are talking about we are looking inside the word. तत्र शब्दस्य सिद्धौ यः प्रत्ययः भ्याम तस्मात् पूर्वं विद्यमानं यत् प्रातिपदिकं तस्य अपि पदसंज्ञा अस्ति. So actually inside Rajabhyam there are two padas. There is a Raja pada in a different context, and there is a Rajabhyam pada which is the real pada. When you say Vakye padani eva santi, that pada is Suptingantam padam, that is Rajabhyam. Whereas in grammar, purely for Prakriya process, Rajan ityasya api padasamya avashyam asti. Anyadekam udaharanam. Shasha. See how much now you know. Shasha plus super. Shasha is 6. Shasha plus super. इत्यत्र शश इति शब्दस्य पदसंज्ञा भवति. सकारादि प्रत्यय अस्ति सप्तमी बहुवचनस्य. अतः शश इत्यस्य पदसंज्ञा भवति. पदसंज्ञायां सत्यां झलाञ्जशोन्ते इति पदान्तचष्ट्वे षड प्लस सु. देन डहसि धुट् इति वैकल्पिके धुडागमे षड प्लस ध प्लस सु. खरिच इति चर्त्वे षड प्लस त प्लस सु. पुनः खरिच इति डकारस्य चर्त्वे षट प्लस त प्लस सु षट्सु इति रूपं सिद्ध्यति. Now you will understand why I was forcing that you must know Dasi, Dhut and Kharicha and Jalanjashonte by heart, and why we spend so much time on the Sandhi Prakaranam. Once you have by hearted the rules of Sandhi and done all the exercises, Subhanta Prakriya is a piece of cake. So Shasha plus Super ityatra etani sarvani sutrani upayujya ante Shattasu iti rupam siddhyati. अनेन प्रकारेण प्रातिपदिकस्य पदसंज्ञायां सत्यां पदविशिष्टानि कार्याणि कृत्वा अग्रे अंतिमं रूपं सिद्ध्यति. So another example for the tadhita pratyaya is also given. You can take a look at it later on. The sutras, I think I have been forcing you to stay for so long, so I'll just skip the sutras. You can read on your own. I have explained everything.
So Swadishva Sarvanamasthane ityatra su adishu इत्यस्माद् आरभ्य सर्वनामस्थानसंज्ञेषु प्रत्ययेषु परेषु पदसंज्ञा भवति. This is the utsarga, and then the next sutram yachibham, it will block that padasamnya in specific cases to get the bhasamnya. So I have explained over here. Prakruta sutrena ukta bhasamnya padasamnyam nityam badhate. So su ityasmad arabhya panchama adhyayasya samaptim yavad vidyamaneshu yakaradishu ajadishu sarvanamasthana bhinneshu pareshu pratyeshu pareshu bhasamnya bhavati, and in other cases it is padasamnya. So in the interest of time, I will not teach the slides of the sutras. You can go take a look. If there are questions, we can discuss on the group. Now the technical discussion of the class is over, but I still need 5-7 more minutes because there is something very interesting that I want to discuss. So what I have discussed today and yesterday together is the Pithika. I have taught you the topic of the Pratipadikam. I have taught you the topic of the Pratyaya, and starting from tomorrow's class, we are going to learn the sutras that will do that addition. So Pratipadikam plus Pratyaya. And for which Pratipadikas? Purvasmin Pathe Kasmin Maya Uktam Asit, Tatra Saptatihi Pratipadikani Santi. So we have to learn the entire Subanta Prakriya for 70 different words. So Rama, Sarva, Haha, Vishwapa, Muni, Kati, Dvi, and so on. I have listed all the 70 words on the screen. These are the Pullinga words, these are the Strilinga words, and these are the Napumsakalinga words. For all these words, for all 21 pratyas, so 70 words multiplied by 21 pratyas, if you ignore the duplicates, 17 pratyas. So 70 words into 17 pratyas. All those prakriyas we have to study. Etesham saptatehe shabdanam subanta prakriyaha asmabhi sakalyena adhyetavyaha, and we have only 8 classes remaining. 2 classes are done. Therefore, classes are going to be longer and lots of interesting material will be discussed in these classes. Now, more importantly, I firmly believe that just like Sandhis, you had to work these things out and only then you understood. In the same way, for Subanta Prakaranam also, it is a compulsory, it is a must that you all should work out the full prakriyas for all these 70 words. Otherwise, you will not be able to understand Subanta Prakaranam to the full way in which I really expect. Therefore, as a part of this course, a dedicated Abhyasa Pustakam has been created to work out the Subanta Prakriya for these prescribed 70 words. So I have on the website, I already have uploaded a link, Abhyasa Pustakam for the Subanta Prakaranam. There is this dedicated Abhyasa Pustakam that I have created. This Abhyasa Pustakam has a list of all the 70 words in the beginning. You make a copy of this. So just click here to make a copy of this document. This workbook is a part of the Ashtadhyayi Parichaya course. It contains a total of 70 words whose entire prakriya has to be filled regularly as the course proceeds. Not after 3 weeks or on a Purnima which falls on Thursday. Not like that. Regularly as the course proceeds. At the end of each class, you will receive specific instructions about which portion of the Abhyasa Pustakam has to be completed. Please finish the assigned work promptly to avoid accumulation of tasks towards the end. And most important, I have created a monster and I am requesting you not to use that monster. So kindly do not look the answers on ashtadhyayi.com. Otherwise, you just click on the word and on the right side, the prakriya will appear. But then there is no learning. So maybe I'm the only one in the world who is saying don't use the website that I have built. So kindly do not look at the answers on ashtadhyayi.com, and then you have the entire, I have collected the sutras to remember in the beginning. You can just skip that for now. At the end of the course, this will be a good summary. But other than that, akaranta pullingaha rama shabdaha, then akaranta pullingaha sarva shabdaha. So make a copy and just type over here. It's okay if you can just keep on increasing the size of the square as the prakriya proceeds. I have given you one example over here. Just make a copy and start filling that
exactly in this way. So use these arrows, use the sutra number, square brackets, and so on. Use exactly this format. So as a part of this course, a dedicated Abhyasa Pustakam has been created to work out the Subanta Prakriya of these words. The Abhyasa Pustakam is available as a Google document in this link. It's also linked from the course page over here, Abhyasa Pustakam. At the end of every class starting today, specific portions of the Abhyasa Pustakam will be mentioned. Try to fill in all those prakriyas within a week or so. Rest assured, you will be able to fill the prakriyas purely by using the sutras taught in the course so far. So for example, if I ask you to fill the prakriya for Atman plus Bhyasa, it's not a surprise. Atman plus Bhyasa, you know there will be Padasamnya, Nakarasya Lopaha Bhavati, Bhyasa Ityatra Sasajushoruhu, Kharavasani or Visarjanya. So you know everything. So everything is taught in the course starting from class number 1. No extra sutras will be needed. If you, and there are some students who are not comfortable working on a computer, so if you prefer writing down the prakriyas, please create a new dedicated notebook, copy down the contents of the Abhyasa Pustakam there. Contents of the Abhyasa Pustakam means what? It's only rough, it's only empty entries. You just have to write the Pratipadikam plus Pratyaya and show the prakriya. Kindly do not see the prakriyas on ashtadhyay.com before you complete the exercises. That would defeat the whole purpose of creating the Abhyasa Pustakam. If you do this exercise on a regular basis, by end of the 10th class of this module, your entire Abhyasa Pustakam will be filled and you would have written down the Subanta Prakriya for all the 70 words. So 70 multiplied by 21. You can fill the Abhyasa Pustakam individually on your own, or you can form groups and discuss the prakriyas collectively. So it is perfectly okay to create groups like how you did for Sandhi, some of you did for Sandhis and so on. Create groups, discuss prakriyas, all of you can write down while in that group discussion itself. That is also acceptable. The end goal is that everybody should be able to write down the prakriyas for all 70 words fluently. Filling the Abhyasa Pustakam is a huge task. Students are expected to do it on a regular basis. Therefore, there will be no separate homework in this module. That's the reason why there was no homework yesterday. This is your recurring homework for this entire module. No additional homework will be given. And then this I am still thinking whether this should be a self study or whether this should be submitted. This is what I have not made up of my mind. I have written over here that the entire Abhyasa Pustakam should be submitted as a special homework, but I have to question myself how I am going to check such a big Abhyasa Pustakam for every student. So whether it has to be submitted or whether it is just a self-work, I will keep it aside. We will discuss it maybe a little bit later on. But at least fill the Abhyasa Pustakam whether or not you have to submit it. And just like the previous module, even at the end of this module, a separate class will be conducted where the students will be asked to speak out the prakriya for various Subanta forms. Everybody is required to participate. Participation will be a graded activity. So what part of Abhyasa Pustakam is to be filled today? Adhodattanam Shabdanam. Numbers are also given from the Abhyasa Pustakam. Adhodattanam Shabdanam Prathama Ekvachanam Supratyam Vihaya तथा च प्रथमा संबोधन एकवचनम संबुद्धि प्रत्ययम विहाय अन्याः प्रक्रियाः लेखनीयाः. So for all these words, just write all the prakriyas except for prathama ekvachan and prathama sambodhan ekvachan. Tatra भ्याम भिज भ्यस सुप प्रत्ययेषु परेषु प्रकृतेः पदसंज्ञा भवति. पदसंज्ञायां सत्यां पदकार्यं करणीयम्. Already taught. अन्यत्र केवलं वर्णमेलनम ऋत्व विसर्गातिकं कार्यमस्ति. So for example, Vanij, Su is not to be done. You just do Vanij plus Au, it will be Vanijau. Vanij plus Jasa, Jakarasya itsamya. Vanij plus Asa, Vanijas. Sakarasya Rutva Visargaha, Vanijaha. So in this way, you will do the entire prakriya. When you do Tritiya Dvivachanam, Vanija plus Bhyam, Vanij ityasya padasamnya, padasamnyayam satyam choho kuhu iti kutvam, chakarasya kutve gakaraha, vanigabhyam. So you will be able to derive the entire Vanij word. In the same way, you will be able to derive Sugana word. I have mentioned that in case of Supratyay, remember to apply Gnoho Kuktukshari. Marut word, Agnimat, Surud, Gup. द्विष्य इति शब्दः तत्र डसि धुट्ट इति सूत्रस्य प्रयोगः करणीयः. I have shown it as an example. वाच शब्दः, क्षुध शब्दः, अनुष्टुभ शब्दः. So all these words in the Abhyasa Pustakam you will be able to fill
purely based on the Pada Samya that we learned today and the Pada Vishishta Karyam that we have seen in the previous modules. So that's it for now. Lots of exercise, but unless we work it out, it's not possible to get mastery in the Subanta Prakaranam. So I will be probably lenient. I'll not ask you to submit the homework. It will be self-study. So those of you who are not able to spend time or are not able to complete the Abhyasa Pustakam fully, you are at loss, but there is nothing I can help. Try to do it fully on your own or in the groups, but otherwise at some point in time, at least after the course is over, try to do it. That will only help you towards mastering the Subanta Prakaranam. So I talked enough. Samapayamaha. Prashnaha santi chet avashyam swikaromi. No chet samapayamaha. I'll wait for a minute if there are any raised hands. If there are no hands, we will conclude. अस्तु समापयामः अग्रिमे सप्ताहे नियमितरूपेण कक्षाद्वयं भविष्यति the classes will be longer like what we have today because unfortunately I have to cover the material and I don't want to go beyond 10 classes परन्तु पश्यामः समापयामः अष्टाध्यै जगन्माता यस्य चित्तात् समुत्थिता वेदानामुपकाराय तस्मै पाणिनये नमः शब्द ब्रह्म समाराध्य कृतवान्यो विलक्षणं सर्वाश्चर्यमिदं शास्त्रं तस्मै पाणिनये नमः येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानचं भिन्नं तस्मै पाणिनये नमः धन्यवादः।